पूज्याः तेषां स्मरणार्थं कर्नाटक संस्कृत विश्वविद्यालयेन एकदिनात्मिका इयं वाक्यार्थसभा आयोजिता विद्यते। सभायामस्याम् अनेके विद्वत्प्रवराः पूज्याश्च समुपस्थास्सन्ति। सभायाः अध्यक्षं वहन्ति कर्नाटक संस्कृत विश्वविद्यालयस्य कुलपतयः आचार्याः का ई देवनाथन महाभागाः। तानहं सभक्तिश्रद्धं सम्प्रणिपत्य तेषाम् अनुमतिं स्वीकृत्य इयं सभा अत्र आरभ्यते। अस्यां सभायां मुख्यातिथिरूपेण समुपस्थिताः सन्ति श्रीमज्जयतीर्थ विद्यापीठस्य प्रांशुपालाः पूज्याः सत्यध्यानाचार्य कट्टी महाभागाः अत्र समुपस्थिताः सन्ति। तानहं सभक्तिश्रद्धं सम्प्रणिपत्य तेषाम् अनुमतिं स्वीकृत्य सभायाम् आरभ्यते। आदौ वैदिक्या प्रार्थनया सत्रस्य आरम्भः भवति। तदर्थं न्यायभाग मुख्यस्थाः भास्कर भट्ट जोशी महोदयाः अत्र समुपस्थिताः, ते प्रार्थयन्ति। प्रणो यच्छत्वर्यमात्रभूषा प्रसरस्वती प्रवाग्देवी दधातु नः रमणं बृहस्पतिमिन्द्रं दानाय चोदया वाचं विष्णुग सरस्वती ग सवितारं च वाजिनं। तेभ्यः धन्यवादाः समर्प्यन्ते। स्वागतेभ्यः विद्वत्प्रवरेभ्यः स्वागतमुखान्तिव्याहर्तुं न्यायविभाग मुख्यस्थान् भास्करभट्टजोशी महोदयान् अहं प्रार्थये। सर्वप्रणामाः। अत्यन्त सरलाः नैकशास्त्रविशारदाः पूर्वभूत न्यायविभागस्य आचार्यपदे विराजमानाः विद्वन्मण्डलमण्डिताः आसन् प्रोफेसर् बी वि वेङ्कटरमणवर्याः। केवलं सामान्यसभा आयोजनेन तेषां स्मरणं न युज्यते इति कृत्वा शास्त्रजिज्ञासूनां सदुपकाराय च न्यायवैशेषिकविभागेन महता संकल्पेन इयं प्रोफेसर् वि वि वेङ्कटरमणस्मृतिवाक्यार्थसभा समायोजिता वर्तते। तदर्थम् अस्माभिः सम्प्रार्थिताः अस्माकम् आह्वानम् उरुरीकृत्य समागतास्सन्ति जयतीर्थविद्यापीठस्य प्राचार्याः आचार्याः सत्यध्यानकट्टिवर्याः। इमे आचार्याः न्यायादिशास्त्रेषु बहुपरिश्रमाः प्रशासनकुशलाः विद्वन्मण्डलमण्डिताः भवन्ति इमे आचार्याः। एतेषां साहाय्यं विना अखिलभारतीयस्पर्धाः सञ्चालयितुम् अशक्याः आसन्। एतेषां साहाय्येनैव ताः स्पर्धाः अस्माभिः सञ्चालिताः। एतादृशेभ्यः विशिष्टेभ्यः आचार्येभ्यः कर्णाटकसंस्कृतविश्वविद्यालयस्य पक्षतः न्यायवैशेषिकविभागपक्षतश्च भवतां समेषां पक्षतश्च स्वागतकुसुमानि समर्पयामि। अस्य उद्घाटनकार्यक्रमस्य अस्य अध्यक्षाः सम्मान्याः प्रातःस्मरणीयाः परमनैयायिकाः कर्णाटकसंस्कृतविश्वविद्यालयस्य कुलपतयः
न्यायपूर्वमीमांसा उत्तरमीमांसादिषु शास्त्रेषु कृतभूरि परिश्रमाः प्रथितयशस्काः आचार्याः केई देवनाथन वर्याः समुपस्थिताः सन्ति तेभ्यः कुलपतिभ्यः न्याय वैशेषिक विभाग पक्षतः भवतां समेषां पक्षतश्च स्वागतं ब्रवीमि। अस्यास्य विश्वविद्यालयस्य कुलसचिवेभ्यः प्रोफेसर गिरीशचंद्र वर्येभ्यः स्वागत वचनानि व्याहराम्। वीर नारायण पांडुरंगी वर्येभ्यः स्वागतं व्याहरामि। शास्त्र निकायाध्यक्ष प्रोफेसर शिवानी महाभागायाः कृते स्वागतं विनिवेदयामि। संस्कृत निर्देशनालयस्य निदेशकेभ्यः प्रोफेसर सी पालय्य महाभागेभ्यः स्वागतं आविष्करोमि। एवं बीवी वेंकटरमण वर्याणां शिष्येषु केचन विषयोपस्थापनाय अस्माभिः संप्रार्थिताः भवन्ति। तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य व्याकरण विभागस्य सहाचार्याः डॉक्टर पंकज व्यासवर्याः अत्र समुपस्थिताः सन्ति। एवं हिमाचलस्थ केन्द्रीय संस्कृत विश्वविद्यालयस्य सहायक प्राध्यापकाः एन वैथी सुब्रह्मण्यन वर्याः अपि समुपस्थिताः सन्ति। बेंगलुरुस्थ पूर्णप्रज्ञा विद्यापीठस्य अध्यापकाः विद्वान के एस कृष्णवर्याः समुपस्थिताः सन्ति। एवं बेंगलुरुस्थ एतेभ्यः स्वागतं व्याहरामि। एवं महापाठशालायाः पाठशालायाश्च अध्यापकाः अत्र समुपस्थिताः सन्ति। तेभ्यः समेभ्यः स्वागतं व्याहरामि। अगरतलस्य कार्यक्रमस्य संयोजकाः भवन्ति तत्र डॉक्टर वेंकटनाथन वर्यः डॉक्टर लक्ष्मी महाभागा विद्वान वेदेश नागसंपिके वर्याः। एतेभ्यः स्वागतं ब्रवीमि। विश्वविद्यालयस्य समेभ्यः अध्यापकेभ्यः भास्करभट्टः संशोधन सहायकेभ्यः अधिकारी वर्गेभ्यः कर्मचारिभ्यः अस्मिन् कार्यक्रमे समुपस्थितेभ्यः विद्वद्वरेण्येभ्यः छात्रेभ्यः समेभ्यः पुनरेकवारं स्वागतं आविष्कृत्य विरमामि विस्तरात्। धन्यवादाः। भास्कर भट्टः श्रूयते वा न वा? श्रूयते वा आचार्यः? किमपि मया उच्यमानमस्ति, न श्रूयते वा? श्रूयते, अधुना श्रूयते। तत्र अगर्तलातः तत्र केन्द्रीयसंस्कृतविश्वविद्यालयतः विद्वांसः गणेश्वर झा महाभागः आगतः। गणेश्वर झा महाभागाः समुपस्थिताः सन्ति। तेभ्यः विश्वविद्यालयपक्षतः स्वागतं ब्रवीमि। एवं बिल्वेश वर्याः विद्वांसः एते काशीस्थाः, एतेपि अत्र समुपस्थिताः सन्ति। तेभ्यः स्वागतं ब्रवीमि। बिल्वेश महाभागः आगतः वा न जाने अहं, गणेश्वर झा महाभागः अस्तु दृश्यन्ते। आगताः सन्ति आचार्य? आगताः सन्ति। बिल्वेश महाभाग, बिल्वेश शर्म महाभागः आगताः सन्ति। गणेश्वरनाथ झा महाभागः समुपस्थिताः सन्ति। उपस्थिते भाषणं कर्तुं शक्नुवन्ति अधुना? ते तु मध्ये मध्ये वक्ष एवं सर्, मध्ये तु विचारार्थं ते भवन्ति। एवं सर, एवं सर। अनन्तरं सत्यध्यानाचार्य महाभागः भवतः कृते प्रणमामि। प्रणामाः। प्रणामाः, प्रणामाः, नमस्करोमि, स्वागतम्। इदानीम् आचार्याः भाषन्ते किल? एवम् आचार्य, इदानीं वक्षन्ति। इदानीं नमस्कारः। पूज्याः आचार्य सत्यध्यानाचार्य कट्टी महाभागाः अत्र समुपस्थिताः सन्ति। तानहं सम्प्रार्थये अध्यक्षभाषणेन अस्मान् पुनन्तु इति। सर्वेषां प्रणामाः। नमस्सदसे नमस्सदस्पतिभ्यः। अद्य इयं
संरब्ध स्मरणांजलि सभा यूनः चतुःशास्त्र विदुषः वेंकटरमणाचार्यस्य स्मरणाय वत्सरः इदानीं पूर्णः मनः दुःखपूर्णः वाग् गद्गदायते अयम् विद्वान् मधुमधुकरराजो निष्पतन् पौष्पमाप्तुम् ननु परिचयहीनः काननेपि प्रभु स्यात् इति अस्माकं काव्ये सुमध्वविजये अस्ति वाक्यम्। परिचयहीनोपि अस्माकं अतिपरिचितः बन्धुरिव आसीत्। नैकेभ्यः गुरुभ्यः समगृह्णात् नैके शास्त्राणि चतुःशास्त्र विद्वान् वेंकटरमणः समुत्तरः तेनाली परीक्षायां प्राप्नोच्च श्रृंगेरी श्रीचरणानां अनुग्रह विशेषं महापरीक्षा द्वारा पाठितश्च अनेके छात्राः व्याकरणादि शास्त्रेषु महान् परिश्रमोपि दरीदृश्यते। द्वैतवेदांत अध्ययन संशोधन संस्थायाः नैकासु विचारगोष्ठीषु भागं उवाह अयं विद्वान्। एतादृशा विदुषा विना सारस्वतः प्रपञ्चः कृशायितः। भगवान् सद्गतिं प्रदाय प्रदातु अस्मै विदुषे। पुनः भुवं अवतरतु अयं वेंकटरमणः। वेंकटरमणाचार्याणां अत्यंत प्रीति पात्र भूता सभा कर्नाटक संस्कृत विश्वविद्यालयेन अद्य प्रचलन अस्ति। सभायां वेंकटरमणाचार्याणां अनेके शिष्याः व्याकरण विषये विशेषतः अनुवादं कुर्वन्ति। तेषां शिष्याणां विशेषतः अभिनन्दनानि समर्पयामि। गुरुस्मरणं गुरुदक्षिणा नाम अन्यान केवलं गुरुणा यदुक्तं तदेव शिष्याय अनेके जिज्ञास समर्पणमेव गुरुदक्षिणा इति अहं मन्ये। अतः विशेषतः अद्य सर्वे वेंकटरमणाचार्याणां शिष्याः विशेषतः अनुवादं कुर्वन्तु। तेषां सर्वेषाम् अभिनन्दनानि। कुलपतिमहोदयेभ्यः विशेषतः अभिनन्दनम् अभिवन्दनं च कृत्वा अहं विरमामि। प्रणामः, सर्वेषां प्रणामः।
आचार्येभ्यः धन्यवादाः समर्प्यन्ते। अधुना अस्य कार्यक्रमस्य अध्यक्षं वहन्ति विश्वविद्यालयस्य कुलपतयः आचार्याः काई देवनाथन महाभागाः। तानहं सम्प्रार्थये अध्यक्षभाषणेन अस्मान् कुर्वन्तु इति। आचार्य अन्म्यूट् कुर्वन्तु। सर्वेभ्यो नमः। जयतीर्थ विद्यापीठस्य प्रधानाचार्यः अस्माभिः सादरं समाहूताः अत्र आगताः आचार्यः कट्टि सत्यध्यानाचार्यः अन्ये च अस्माकं विश्वविद्यालयस्य कुलसचिवाः संकायप्रमुखाः विभागाध्यक्षाः विभिन्न महाकलाशालानां प्राचार्याः सभायां विशेषरूपेण समागतौ युवानौ व्याकरणशास्त्रे नितान्तं परिश्रमवन्तौ गणेश्वर महाभाग बिल्वेश्वर शर्म महाभागौ अन्ये च श्रोतारः विद्यार्थिनश्च गत पक्षे एकादश्यां तिथौ श्रीमतः वेंकटरमण महाभागस्य वार्षिकतिथिः अभवत्। अस्माभिः तस्मिन् समये कर्तुम् अशक्यमासीत्। इदानीं किमपि स्मरणार्थं किञ्चित् कर्तव्यम् इति चिन्तितम्। अस्माकं डाक्टर् भास्करभट्टमहाभागः सपद्येव इमं निर्णयं कार्यान्वितम् अकरोत्। वैद्यसुब्रह्मण्यः तथा रामकृष्णभट्टः कृष्णः अनन्तरं तिरुपति विश्वविद्यालये सहाचार्यपदम् उपाचार्यपदम् अलङ्कुर्वाणः डाक्टर् पङ्कजकुमारव्यासमहाभागश्च अत्र वाक्यार्थप्रस्तुतये समागताः। अभिनन्दनीयाः ते। अस्माकं सत्यध्यानाचार्यमहाभागः मया आह्वानकाले एवं विचिन्त्य आहूताः वेङ्कटरमणमहाभागस्य अन्तिमवाक्यार्थः श्रीमज्जयतीर्थविद्यापीठपरिसरे एव आसीत् अद्वैतसिद्धौ। अहमपि तदानीम् आसम्। आम् आम् आम्। अनन्तरं तस्मिन् सन्दर्भे तत्र कोरोना क्षोभिते देशे विशिष्य बेङ्गलूरुनगरे महती समस्या गतवर्षे आसीत्। चलितोपि जनाः अशक्ताः आसन्, भयभीताः आसन्। तस्मिन् समये एव अयं महाभागः दिवङ्गतः। तस्मिन् समये अस्माकं सत्यध्यानाचार्यमहाभागानां योगदानं बहुभिः न ज्ञायते। अहं वदामि प्रातरारभ्य सायङ्कालपर्यन्तं जनानां सेवां ते कृतवन्तः। तदानीम् आम्बुलेन्स् न लभ्यते स्म, वैदिककर्माणि कर्तुं सर्वेषां क्लेशः आसीत्। अनन्तरं तत्र शय्या न लब्धा, वैद्यशालायां चिकित्सालये शय्या न लब्धा। एतादृशसन्दर्भे बहूनां कृते
फोन माध्यमेन तत्र तत्र परिचय द्वारा सर्वानपि आहूय आहूय यथाशक्ति तैः बहवः उपकाराः कृताः प्रातरारभ्य रात्रि एकादशवादनपर्यन्तं सर्वदा तत्र इदं उपकार इदं महत् कृत्यं तैः अनुष्ठितम् इदम् अहं स्मरामि यतः गतवर्षे अस्मिन् समये अत्र बेङ्गलूरुनगरे स्थितिः कथम् आसीत् इति वयं सर्वेपि जानीमः इदानीं तु भगवतः अनुग्रहेण इदं तु शान्तं वर्तते इतोपि शान्तिः लभ्यते इति वयं तु तथा आश्वासेन वयं भवामः अस्मिन् सन्दर्भे वेङ्कटरमणमहाभागस्य शृङ्गेरी श्रीचरणानां सविधे परीक्षा दत्ता इति कश्चन विषयः उक्तः अस्ति तत्र इदं स्वारस्यमस्ति शास्त्रद्वये तेषां सविधे परीक्षां दत्तवन्तः अत्यन्तं स्वल्पः विशिष्य वेदान्तेतरशास्त्रे शास्त्रद्वये परीक्षां दत्तवान् कः इति चेत् वेङ्कटरमणमहाभागः अन्ये केचन न्याये वेदान्ते दत्तवन्तः मीमांसायां तु वेदान्ते च दत्तवन्तः स्युः कदाचित् परन्तु न्याये व्याकरणे इति वेदान्तेतरशास्त्रद्वये वयं तु इदं तु सामान्यशास्त्रमिति ब्रूमः तत्र परीक्षां दत्तवान् वेङ्कटरमणः एक एव स तु तत्र अस्माकं दौर्भाग्यवशात् दिवङ्गतः तथापि तस्य स्मरणार्थं वयम् इमां काञ्चन अत्यन्तस्वल्पां सभां कुर्मः तत्र ये समागताः तेषां सर्वेषां कृते मम अभिवन्दनानि इतः परं बहु कार्यं बहु वयं वाक्यार्थसभामेव शृणुमः तत्र समयानुसारं ते वाक्यार्थम् उपस्थापयन्तु तत्र अनुबन्धानां विषये पङ्कजकुमारव्यासमहाभागः प्रथमतः वाक्यार्थं करिष्यति श्रीगुरुभ्यो नमः ओं नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमो मद्भ्योगुरुभ्यो शिष्यभ्यो नमो नमः ध्यायं ध्यायं परं ब्रह्म स्मारं स्मारं गुरुर्गृहः कृपया वीडियो आन् कुर्वन्तु आनन्दकौमुदीव्याख्यं कुर्मः प्रौढगुणवर्मां शेषभूषणमीडे शेषाशेषार्थलाभाय दातुं सकलमभीष्टं फलमिष्टे कृपादृष्टिः तत्र अद्य यद्यपि नाम अस्मिन्नेव मासे गतवर्षे सप्तमदिनाङ्के एकादश्यां तिथौ अस्मत् गुरुचरणाः दिवं प्रयाताः महतः दुःखस्य विषयः अयं वर्तते इदानीमपि तेषां पुण्यस्मृतौ इयं वाक्यार्थसभा चाल्यते इति तत्र भागग्रहणाय कश्चन अवकाशः लब्धः अत्र सभायाम् अध्यक्षवर्याः अस्माकं प्रगुरवः भवन्ति आचार्याः कुलपतिवर्याः कायदेवनाथन् महाभागाः तेषां चरणारविन्दयोः मम प्रणतिः समर्प्य अन्ये च ये विद्वांसः वर्तन्ते सभायां ज्येष्ठाः सर्वानपि अभिवन्द्य अनेकान्ताः एकान्ताः इति अनुबन्धानां विषये पक्षद्वयं वर्तते तदादृत्य किञ्चिदिव यथा गुरुभिः नाम अस्माकं तत्र गुरुणाम् एतद्वैशिष्ट्यमासीत् तत् सर्वं भवन्तः जानन्ति किमित्युक्ते व्याकरणशास्त्रे यत्र न्यायशास्त्रस्य सञ्चारः भवति तत्र सर्वत्रापि ते कठिनामपि न्यायप्रक्रियां सुलभया रीत्या किञ्चित् प्रतिपाद्य अस्मान् बोधयन्ति स्म अतः यथा प्रत्याहारविषये वर्तते अनेकान्त एकान्त इति विषये वर्तते अत्र महान् तत्र नाम न्यायसञ्चारः यद्यपि अन्यत्र अन्यत्र व्याख्यानेषु दृश्यते तथापि तैः अपेक्षितं यावत् तैः तद् सर्वदा तदुच्यते स्म अपेक्षितांशः यः भवति स सर्वदा स्मर्तव्यः इति कृत्वा तैः केचन अंशाः न्यायशास्त्रस्यापि विशिष्य तत्र तत्र सूच्यन्ते स्म तत्सर्वं संस्मृत्य इदानीं किञ्चित् उपस्थापयितुम् अभिलषामि तत्र अनुबन्धाः इत्युक्ते तत्र परिभाषेन्दु शेखरे परिभाषाद्वयं वर्तते अनेकान्ताः अनुबन्धाः अनन्तरम् एकान्ताः इति तत्र तस्य लोपः इति सूत्रभाष्ये
अस्तु तर्हि अनेकान्तः इति कृत्वा आदौ अनेकान्तत्वपक्षः आरब्धः ततः वस्तुतस्तु एकान्ताः इत्येव न्यायम् इति ततः परं सिद्धान्तपक्षः उपस्थापितः। तत्र तावत् अवतारिकाम् एवं लिखति नागेशः इत्संज्ञकाः अनुबन्धाः तेषु अवयवत्व अनवयवत्वसन्देहः अतः अनेकान्ताः अनुबन्धाः। तत्र अनेकान्ताः इति शब्देन एकान्तशब्दः अवयववाची भवति अतः अनेकान्तशब्देन अनवयवः इति उच्यते। अनुबन्धशब्देन किम् इत्युक्ते अनुपूर्वकबध्नातेः तत्र अनु इति अप्रधानवाची भवति तत्र कर्मणि घञ् निष्पन्नः अयम् अनुबन्धः इति शब्दः तत्र अनु अप्रधानवाची भवति बध्नादिः उच्चारणार्थः। एवञ्च अनुबन्धः इत्यनेन वस्तुतः तत्र अवयवशक्त्या वक्तव्यं चेत् ये उच्चारणार्थकवर्णास्सन्ति तेषु अतिप्रसङ्गः स्यात् इति कृत्वा अत्र योगरूढिस्वीक्रियते इति तत्र कश्चन पक्षः उक्तः। एवञ्च अनुबन्धशब्दः योगरूढ्या इत्सम्यकवर्णान् बोधयति। तर्हि तत्र एवञ्च आचार्यकर्तृक प्रधानीभूत उच्चारणविषयाः इत्येतादृशरीत्या कश्चन अर्थः तत्र गूढार्थदीपिकायाम् उक्तः। तेषु एतादृश इत्सम्यकवर्णेषु अवयवत्वं वा अनवयवत्वं वा इति सन्देहः यदा आयाति तत् कथम् इत्युक्ते यथा तत्र उपस्थापके उपलभ्यमानस्य अनुबन्धस्य वृक्षे तत्र उपलभ्यमानयोः शाखाबलायकयोरिव इति दृष्टान्तेन तत्र कथं भवति इति तदुक्तं। तत्र एवं वक्तुं शक्यते यथा तत्र आटश्च इति सूत्रमस्ति। आटश्च इति सूत्रे तावत् आटः इति सानुबन्धकात् विभक्तिप्रदर्शनं कृतं पाणिनिना। तत्र विभक्तिदर्शनं वर्तते तेन तस्य अवयवत्वम् अनुमीयते। सन्देहस्य बीजम् उच्यते इदानीं। नाम आटश्च इत्यत्र सविभक्तिक नाम यः विभक्ति सानुबन्धकात् विभक्तिनिर्देशः वर्तते तस्मात् अनुबन्धत्वम्। अन्यथा यदि समुदायः अनर्थकश्चेत् अनर्थकत्वात् तत्र प्रातिपदिकसंज्ञा न भवति। प्रातिपदिकसंज्ञायाः अभावे सुबुत्पत्तिरपि नाम समुदायान् न स्यात् इति तस्मात् आटश्च इति निर्देशः न सङ्गच्छेत् यदि अनवयवत्वम् अनुबन्धानाम् इति तस्मात् अवयवत्वमेव इति वक्तव्यम्। एवमेव अनवयवत्वात् अन्यत्र तावत् उदीचामाङ्गो व्यतिहारः इति निर्देशः वर्तते। तत्र मेङ् इति धातुः वर्तते। तत्र यदि अनुबन्धः यदा पूर्वोक्तरीत्या इदानीम् आटश्च इति समुदायात् यदा विभक्तिनिर्देशः आटश्च इत्यादौ आम् विशिष्टात् विभक्त्युत्पत्तेः दर्शनेन बोधकत्वं विशिष्टे कल्प्यताम्। यतोहि बोधकत्वरूपमेव अर्थवत्त्वम्। अनुबन्धविशिष्टे यदि बोधकत्वं कल्प्यते तावत् अनुबन्धविशिष्टात् विभक्त्युत्पत्तिः सम्भवति अनुबन्धविशिष्टस्य प्रातिपदिकत्वात्। एवं तर्हि अवयवत्वमेव कुतः? प्रश्नः अधुना आटः आटश्च इत्यादौ अनुबन्धविशिष्टात् विभक्तिः उत्पत्तिः दृष्टा। सत्यम्। अतः अनुबन्धे अवयवत्वम् अनेन निर्देशेन ज्ञायते इति तत्र मया उच्यते। अनुबन्धविशिष्टे अनेन निर्देशेन बोधकत्वं कल्प्यत। अनुबन्धविशिष्टे यदि बोधकत्वं भवति तदा अर्थवत्वम् आगमिष्यति। अर्थवत्वादेव अनुबन्धविशिष्टस्य आट् इत्यस्य प्रातिपदिकसंज्ञायां ततः विभक्त्युत्पत्तिः भविष्यति। तर्हि अयं निर्देशः अवयवत्वे न प्रमाणं भवितुमर्हति अपि तु बोधकत्वे प्रमाणं भवतु। तदेव तत्र अत एव तत्र अग्रे तावत् सनः विषये उच्यते। अननुगमस्तु स्यादेव खलु। कुत्र अनुबन्धविशिष्टस्य अर्थव बोधकत्वं, कुत्रचित् अनुबन्धरहितस्य बोधकत्वम् इति तथा बोधकत्वं कल्पनीयम्। सम्भवति किमर्थं द्विधा बोध अनुबन्धविशिष्टस्यापि बोधकत्वम् अनुबन्धरहितस्यापि बोधकत्वम् इति? तदग्रे तदेव मया अग्रे प्रतिपादयिष्यते। किम् इत्युक्ते बोधकत्वप्रयुक्तैव अवयवत्व अनवयवत्व किं एवं किल महोदयः? अधुना अनुगमस्तु न अननुगमस्तु न भवति। यतोहि यत्र अनुबन्धविशिष्टात् विभक्त्युत्पत्तिः तत्र अनुबन्धविशिष्टे एव बोधकत्वम् अस्ति।
यत्र अनुबंध यथा राम इत्यादौ तत्र कश्चन अनुबंधः न वर्तते अतः राम इति समुदाये एव बोधकत्व रूपम अर्थवत्त्वं भवतु तथा नास्ति खलु इदानीम् अनुबंध विनिर्मुक्तस्य एव पदार्थस्य उपस्थितिः यत्र उपस्थितिः इति सिद्धान्तः तत्र का कथा उच्यते इति तत्र तु अनुबन्ध अनुबन्ध विनिर्मुक्त पदार्थोपस्थितिः भवतु किन्तु तत्र श्रूयतां यत्र ङित् धातुः इति व्यवहारः क्रियते अनुबन्ध तादृशानुबन्धकः धातुः इति व्यवहारः यत्र अपेक्षते तत्र अनुबन्ध विशिष्टस्य कल्प्यते उत तान्मात्रस्य कल्प्यते न न अनुबन्धरहितस्यैव धातुसंज्ञा न तु अनुबन्धसहितस्य क्लेशः भवति खलु इदानीम् अनुबन्धविशिष्टस्य बोधकता अस्ति चेत् तत्र अनुबन्धविशिष्टस्यैव धातुत्वमपि अस्तु तत्र तु अनुबन्ध विशिष्टात् विभक्ति उत्पत्ति आचार्यैः बीजः अधुना बीजत्वेन कः निर्देशः दत्तः आटश्च इत्यादौ अनुबन्ध विशिष्टात् विभक्ति उत्पत्तिः दृश्यते तस्मात् अनुबन्धे अवयवत्वं ज्ञायते अनेन निर्देशेन विशिष्टात् विभक्ति किञ्चित् आचार्य एतादृश शङ्कैव नोदयति यदा इदानीम् अवयवत्व अनवयवत्वयोः निश्चयो न जातः तदेव बीजमेव उपस्थाप्यते मया किमुच्यते बोधकता संशय प्रयुक्त अवयवानवयवत्व सन्देहः वक्तव्यः तदेव मया अग्रे बोधकता आचार्यः सन्देहः तदेव आचार्यः मया अग्रे प्रतिपादयिष्यते यथा सन् विषये उदाहृत्य इदानीं सनः तत्र सका नाम नकारः सन् इत्यस्य अवयवो वा स इत्यस्य अवयवो वा इत्युक्ते बोधकत्वप्रयुक्तमेव अत्र अवयवत्व अनवयवत्व इति सन्देहः वक्तव्यः अन्यथा श्रवणमात्रेण एवं किल अन्यथा श्रवणमात्रेण बोधकताप्रयुक्तम् एव इदं संदिग्धत्वं भवति एवं तदेव तत्र अग्रे प्रतिपादिष्यते अतः आदौ तत्र बीजत्वेन तत्र यत् उपस्थाप्यते तर्हि अनवयवत्वादेव उदीचां माङ्गो व्यतिहारः इति निर्देशः वर्तते तत्र माङ्गः इति निर्देशः कथं वा उपपद्येत यतोहि तत्र एजन्तत्वं न भवति खलु उपदेशावस्थायां तस्माद् एतादृशसन्देहे सति तत्र पक्षद्वयं यद्वर्तते तस्य लोपः इति सूत्रभाष्ये तत्र आदिमं पक्षं तत्र उपस्थापयति ग्रन्थकारः अनुबन्धाः अनेकान्ताः इति तर्हि अत्र तावत् काचित् अनुमानप्रक्रिया आश्रिता नाम गुरुभिः यावद् उक्तं तावदेव मया अत्र प्रतिपादयिष्यते तदतिरिच्य वैशिष्ट्यं मम किमपि तत्र न भवति तर्हि अनुबन्धानाम् अनवयवत्वं साधयितुं या अनुमानप्रक्रिया आश्रिता तत्र यथा तत्र बहुभिः उक्तं तत्र कुत्र इत्युक्ते तत्रैव पर्यवसानं भवति सन् इति वर्तते गुप्तिचिकिद्भ्यः सन् इत्यनेन विधेयः यः सकारः वर्तते सः लक्ष्ये दृश्यते जुगुप्सते इत्यादौ परन्तु पाणिनिना यत् प्रयुक्तं सूत्रं तत्र तु सन्निति दृश्यते तर्हि एतत् श्रवणमात्रेणापि तत्र यदि अवयवशः विभागं कुर्मः वयं वर्णानां नाम सकार अकार अनुपूर्विदृष्ट्या सकार अकार नकार इति अनन्तरं स इति यः विधेयः वर्तते तस्य सकार अकार इति मात्रं तर्हि तावतैव सन्देहस्य निवृत्तिः भवति चेत् कथं वा अवयवत्व अनवयवत्व विषये तत्र संशयः इत्युक्ते ओहो तत्र एतादृशरीत्या संशयः नास्ति बोधकत्वप्रयुक्तसंशयः तत्र वर्तते इति कृत्वा श्रवणमात्रेण तन्न निवर्तते इति हेतोः अनुमानेन अत्र काचित् प्रक्रिया आश्रीयते तस्मात् तत्र ग्रन्थकारेण लिख्यते अनेकान्ताः अनवयवाः इत्यर्थः यो ह्यवयवः स कदाचित् तत्रोपलभ्यते एव अयं तु न तथा तदर्थभूते विधेये कदापि अदर्शनादिति तत्र इत्यनेन विधेये इत्यर्थः लभ्यते इत्युच्यते तदर्थभूतशब्दे तत्शब्दस्य अर्थः भवति बोधकः इति यथा जुगुप्सते इत्यत्र सकारस्य बोधकः भवति गुप्तिचिकिद्भ्यः सन् इत्यस्य सन् इति अतः सूत्रघटकीभूतः यः नाम सनः विधेयः लक्ष्यस्थः सकारः स तस्मात् स इति तदर्थभूतविधेयः भवति तर्हि सनः नकारः तस्य विधेयसकारेण साकं न कदापि दृश्यते अतः स न सनः अवयवः इति उक्तं तत्र अनुमानप्रक्रिया कीदृशी इत्युक्ते तत्र यथा प्रतिज्ञा हेतु उपनय इत्यादिरीत्या अस्माभिः पञ्च अवयववाक्यानि उच्यन्ते तत्र उच्यते अनुबन्धाः अनेकान्ताः इति प्रतिज्ञावाक्यं यो ह्यव नाम तत्र भवन्तः यतोहि न्यायशास्त्ररीत्या किञ्चित् प्रतिपाद्यते यत्र दोषः भवति भवद्भिः ज्येष्ठैः तत्र समीकर्तव्यं तत्र अनुबन्धाः अनेकान्ताः इति प्रतिज्ञावाक्यं भवति यो ह्यवयवः स कदाचित् तत्रोपलभ्यते एव इति उदाहरणवाक्यं वर्तते
अनेन उदाहरणेन उदाहरणवाक्येन अत्र व्यतिरेकव्याप्तिः सूचिता भवति यथा तत्र भवन्तः जानन्ति अन्वयव्याप्तौ साधनं नाम हेतुः यः भवति सः व्याप्यः भवति साध्यश्च व्यापकः भवति यथा यत्र यत्र धूमः तत्र तत्र वह्निः इत्युच्यते व्यतिरेकव्याप्तौ तु साध्याभावः व्याप्यः भवति साधनाभावश्च व्यापकः भवति इति सर्वविदितः विषयः तथा सति यत्र यत्र वह्न्यभावः तत्र तत्र धूमाभावः इति तद्वत् प्रकृतये अनवयवत्वं साध्यं किल तर्हि अनवयवत्वं साध्यं तदर्थभूते विधेयेकदाप्यदर्शनात् इति हेतुः तर्हि अनवयवत्वं यत् साध्यं वर्तते तर्हि साध्याभावो नाम प्रकृते व्याप्यः भवति इति हेतोः अनवयवत्वाभावः नाम अवयवत्वम् इति व्याप्यः तदर्थभूते विधेये कदाप्यदर्शनादिति यः हेतुः तस्य अभावः इदानीम् उच्यते साधनाभावः तर्हि तदर्थभूते विधेये कदाप्यदर्शनाभावः इति व्यापकः एवञ्च व्यतिरेकव्याप्तिस्वरूपं कथं फलति इत्युक्ते यत्र यत्र अवयवत्वं तत्र तत्र विधेये दर्शनत्वम् इति खलु आयाति तथा सति आचार्य सत्यमेव किल विधेयदर्शनं तर्हि योह्यवयवः स कदाचित् तत्रोपलभ्यते एव इति वाक्येन व्यतिरेकव्याप्तिं प्रदर्श्य ततः अयं तु न तथा इति उपनयनवाक्यं तत्र उपनयवाक्यं तत्र वर्तते ततः अनुबन्धाः अवयव इव विधेयेन दृश्यन्ते इति तस्मात् अनुबन्धाः अनेकान्ताः इति निगमनं क्रियते इति एषा प्रक्रिया या वर्तते अनुमानप्रक्रिया सा ग्रन्थकारेण प्रकृते आश्रिता तत्र पक्षतावादिनः ये केचन भवन्ति तेषां मतेन किञ्चित् अत्र उपस्थाप्यते अनुमितौ साध्यसंशयरूपपक्षता कारणम् इति खलु उच्यते तर्हि संशयो नाम एकस्मिन् धर्मिणि विरुद्धनानाधर्मवैशिष्ट्यावगाहि ज्ञानम् इति किल तर्हि प्रकृते नाम एकस्मिन् धर्मिणि नाम अनुबन्धे अवयवत्व अनवयवत्व इत्येतत् विरुद्धधर्मद्वयभानम् इति अनेकान्त अनुबन्ध इत्यत्र अनुमितौ अनेकान्तत्वं साध्यम् अनेकान्तत्वं नाम अनवयवत्वम् एतद्विषयकः संशयः भवति अनुबन्धविशेषकः अनवयवत्वप्रकारकः तथा अनवयवत्वाभावप्रकारकः इति तत्र अनवयवत्वाभावो इत्युक्ते अवयवत्वाभावाभावः इति पुनः अवयवत्वम् इत्येव पर्यवस्यति तर्हि एवं वक्तुं शक्यते अनुबन्धाः अनवयवाः अनवयवत्वाभाववन्तो वा इति अनेन तत्र ततः अग्रिमपरिभाषया वर्तते नाम किमर्थम् एतदारब्धम् इत्युक्ते अत्र इत्संज्ञकाः अनुबन्धाः तेषु अवयव अनवयवत्वसन्देहः इति उभयोरपि सन्देहविषये तत्र आरम्भः कृतः खलु नो चेत् एकस्यैव सन्देहेन तत्र वा इति शब्देन अवयवो वा इत्युक्ते अनवयवो वा इत्यपि तत्र आयाति इति हेतोः प्रकृते अग्रिमपरिभाषायाम् एकान्ताः अनुबन्धाः इत्यत्रापि संशयस्वरूपम् एवमेव भवितुम् अर्हति अनुबन्धाः अवयवाः अवयवत्वभाववन्तो वा इत्यनेन किम् आयाति प्रकृते समन्वयं कुर्मश्चेत् यः अवयवत्वप्रकारकः अवयवत्वाभावप्रकारकः संशयः अनेकान्ता इत्यत्र वर्तते अनेकान्ता अनुबन्धः इत्यत्र स एव एकान्ताः अनुबन्धः इत्यत्रापि आयाति तर्हि ग्रन्थकारेण अवतारिकायाम् अवयवत्व अनवयवत्सन्देहे इति यल्लिखितं नाम उभयविधं यत् प्रदर्शितं तत् कथं सङ्गच्छते यतः अवयवविषयकः अथवा अनवयवविषयकः अवयवविषयकः उभयविधसंशयस्य स्वरूपम् आपाततः एकविधमेव खलु तथा सरि अन्त अन्यतरस्य उपादानेनापि परिभाषाद्वयस्यापि पक्षतात्वं सम्भवति तर्हि उभयविधसन्देहस्य तत्र उपादानं किमर्थं व्यर्थं किल इति चेत् अत्र उच्यते अनेकान्ताः एतदपेक्षया सुलभतया एवं वक्तुं शक्यते एवम् अवयवत्वसन्देहे सति अनवयवत्वसन्देहे सति इति किल वक्तव्यम् एवम् इति किमर्थं कोटिद्वयं तत्र प्रदर्शितम् उभयोः उपादानेन उभयोः उपादानं किमर्थं किमर्थम् इत्युक्ते तदेव अग्रे इदानीं निरूप्यते तर्हि तत्र अनेकान्ताः अनुबन्धः इति अनुमितौ अवयवत्वाभावप्रकारकः अवयवत्वाभावाभावप्रकारकः संशयः तथैव एकान्ताः अनुबन्धः इत्यत्र अवयवत्वप्रकारकः अवयवत्वाभावप्रकारकसंशयः इत्युच्यते तर्हि एतादृशसंशयकोटौ अवयवत्वाभावप्रकारकसंशयः यद्यपि समानः तथापि अवयवत्वप्रकारकः नाम एकान्त इत्यत्र अवयवत्वाभावाभावप्रकारकः अनेकान्त इत्यत्र
एतद् उभयं समानं नास्ति यद्यपि तत्र पर्यवसानं अवयवत्व इत्यत्रैव आयाति तथापि यथा घटद्रव्ययोः एकया रीत्या एकत्वेऽपि घटत्वद्रव्यत्वरीत्या भिन्नत्वं भवति तद्वत् प्रकृते अवयवत्वाभावाभावस्य तात्पर्यम् अवयवत्वे अस्ति चेदपि एकत्र भावपदार्थः उच्यते एकत्र अभावपदार्थः उच्यते इति कृत्वा ग्रन्थकारेण यत्र संशय नाम संशये तत्र कोटिद्वयं यद्दत्तं तत्र उपादानं कृतं तत् सम्यगेव इति वक्तुं शक्यते इति एतत् समाहितम् एवञ्च प्रकृते अनेन अनया रीत्या अनुमानप्रक्रियया अनुबन्धानाम् अधुना संशयः साध्यप्रकारकत्वे सति साध्याभावप्रकारकत्वम् एव साध्याभावीय साध्यनिष्ठप्रतियोगितायां साध्यतावच्छेदक सम्बन्धावच्छिन्नत्वं साध्यतावच्छेदक धर्मावच्छिन्नत्वम् एवञ्च अभावनिष्ठप्रतियोगितायामपि अभावत्वावच्छिन्नत्वं निवेशितं वर्तते एवं तर्हि यद्यपि अनवयवत्वाभावः अवयवत्वस्वरूपम् एवञ्च अवयवत्वनिष्ठा या प्रकारता सा अवयवत्वत्वावच्छिन्ना भवति अनवयवत्व इत्युक्ते अवयवत्व अवयवत्वाभावत्वावच्छिन्ना सा प्रकारता न भवति एवम् अतः उभयोः उपादानम् इति गुरुभिः सरलरीत्या यद् उक्तम् आसीत् तद् मया उक्तम् तत्र तावत्पर्यन्तं तैः न परिष्कृतं सरलैः शब्दैः तत् निर्णयः उच्यताम् अनेकान्तः उत एकान्तः अनुबन्धः एवं तर्हि तत्र प्रकृते अनया तावत् अनुमानप्रक्रिया अनुबन्धानाम् अनयत्वं संसाध्य तत्र पुनः कश्चन प्रश्नः भवति यदा अनुबन्धानाम् अनवयत्वं वर्तते तर्हि इदानीं षित् कित् इत्यादौ तत्र तावत् चकारः इति यस्य ककारः इति यस्य इति एतादृशव्यवहारः कर्तुं न शक्यते कुतः यदा तत्र अवयवत्वमेव नास्ति तर्हि अवयवाविभावरूपस्य सम्बन्धस्य षष्ठ्यर्थतायाः वक्तुमेव अशक्यत्वात् सामीप्यस्य च षष्ठ्यर्थत्वाभावात् सामीप्यं तत्र षष्ठ्यर्थः नास्ति इति तत्र भाष्ये उपपादितम् अलन्तिमिति सूत्रविचारे अपि अयं प्रसङ्गः आगतः तर्हि सामीप्यस्य षष्ठ्यर्थत्वाभावादेव तत्र चकारः अवयवः इति ककारः अवयवः इति एतादृशव्यवहारः कथं वा उपपद्यते षष्ठ्यर्थ बहुव्रीहि एव तत्र नोपपद्यते इति कुतः कुतः शप् प्रत्ययस्य इत्यत्र वा नैव नैव शकार नाम इदानीं शप् इति अस्ति तर्हि शकारः इति षित् इति वक्तव्यं चेत् शकारः इति यस्य तर्हि यस्य इत्युक्ते इदानीं सामीप्यं तु तत्र षष्ठ्यर्थः नास्ति तर्हि अवयवत्वाभावे तु इदानीम् अवयवत्वं नास्ति चेत् कथं वा उपपद्यते बहु षष्ठ्यर्थ बहुव्रीहि एव तत्र न स्यात् सम्बन्धित्वम् उच्यते सामान्यतः सम्बन्धित्वम् उच्यतां भवति वा न तथा तत्र न सम्बन्धित्वम् उच्यते तत् अवयवत्वं शकारः इत् इत् गुरुवः इत् शब्दस्य अर्थः अवयवः शकारः इत् अवयवः अवयवत्वं साक्षात् न बोध्यते खलु सम्बन्धः बोध्यते तत् तत्र पर्यवसानं भवति खलु इति इदानीम् अवयवे अवयवार्थे पर्यवसानं वक्तुं न शक्यते इति कृत्वा सामीप्ये एव पर्यवसानं वक्तव्यम् अननुबन्धत्वपक्षे यस्य समीपे शकारः वर्तते इत्यादिकं वक्तव्यमस्ति तत् मर्यादया शब्दमर्यादया न लभ्यते इति अतः तत्र षष्ठ्यर्थ बहुव्रीहि अपि नोत्पद्यते इति हेतोः लक्षणाकल्पनीया इति एवं तदेव तत्र षित्कित् इत्यादौ समीपे अवयवत्वारोपेण समासः तत्र वक्तव्यः इति समाधानं तत्र ग्रन्थकारेण उक्तम् यतोहि तत्र कश्चन नियमः कल्प्यते स्वसमीपोच्चारिते अनुबन्धे स्वनिरूपित अवयवत्वम् आरोप्यते तथा सति शप् क्नु इत्यादि स्थलेषु शबादिनिरूपितम् अवयवत्वं तत्र आरोप्यते तेन विधेयसमीपवर्तिनि शकारे अवयवत्वारोपेण षष्ठ्यर्थ बहुव्रीहि सूपपादः इति वक्तुं शक्यते तर्हि एतादृश सामीप्यारोपे किमपि बीजमस्ति वा नाम तत्र प्रमाणं किमपि अस्ति वा इति चेत् तत्र उपदेशे अजनुनासिक इति सूत्रे भाष्ये उपदेशपदस्य अभ्राटितः इति प्रयोजनप्रतिपादनपरं भाष्यमेव तत्र प्रमाणं भवितुमर्हति इति उच्यते कुतः उपदेशग्रहणाभावे हि आङ्वटितः इति अनुनासिकः यः आकारः वर्तते तस्य आङ्गोऽनुनासिकच्छन्दसि इति सूत्रेण विहितस्य अनुनासिक आकारस्य इत्संज्ञा यदि स्यात् तर्हि आदित्वेन आदितश्च इति तत्र इण्निषेधः स्यात् इति एतादृशरीत्या यः प्रसङ्गः तत्र भाष्ये आगतः तस्माज्ज्ञायते स्वसमीपे
समीपोच्चारित स्वनिरूप समीपोच्चारिते अनुबंधे स्वनिरूपित अवयवत्वम् आरोप्यते इति तद्भाष्यात् लभ्यते। अस्तु तर्हि यदि एवं क्रियते तर्हि अन्यत्र समस्या स्यात्। कुत्र समस्या इत्युक्ते ऊञ्छण् घटशील इत्यादि सूत्रं वर्तते, तत्र छण् प्रत्ययस्य यः नकारानुबन्धः कृतः सः ककार नामक प्रत्यये समीपे अपि पठितः। तर्हि स्वसमीपोच्चारिते अनुबन्धे स्वनिरूपित अवयवत्वम् आरोप्यते इत्युक्ते इदानीं नकारानुबन्धः यः वर्तते सः नकारानुबन्धः कप्रत्ययस्यापि यदि स्यात् तर्हि कप्रत्ययनित्वप्रयुक्तं कार्यमपि प्रसज्येत। तथा सति ऋष्यक इत्यत्र आदिवृद्ध्या आर्षक इति अनिष्टम् आपद्येत। तस्मात् एतादृशशङ्कां मनसि निधाय तत्र ग्रन्थकारः समाधदाति, वैक्षण इत्यादौ तु नित्वप्रयुक्तं कार्यं पूर्वस्यैव भवति न परस्य इति व्याख्यानतः निर्णयम्। तत्र कथं व्याख्यानम् इत्युक्ते तत्रापि प्रमाणम् अस्ति, प्रमाणे द्वयसच् दध्नै मात्रचः इति सूत्रं तत्र प्रमाणं भवितुमर्हति। यतोहि तत्र द्वयसच् दध्नच् इति प्रत्यययोः मध्ये चकारानुबन्धः कृतः। तत्र यः चकारानुबन्धः कृतः यदि स्वसमीपोच्चारिते अनुबन्धे स्वनिरूपित अवयवत्वम् आरोप्यते तर्हि दध्नचः यः चकारः वर्तते, द्वयसजः यः चकारः वर्तते दध्नचः अपि सः अनुबन्धः भवितुम् अर्हति खलु। पुनः तत्र चकारोपादानं किमर्थम् अनुबन्धः तावत् दध्नचः स्यात्। अनेन तत्र एवं व्याख्यातुं शक्यते अनुबन्धेषु तत्र पूर्वस्थितविधेयप्रत्ययादेरेव अवयवत्वम् आरोप्यते न परस्य इति। एतादृशरीत्या द्वयसजः चकारः तस्यैव अवयवः भवति न तु दध्नचः अपि इति एतादृशरीत्या तत्र वारयितुं शक्यते। परन्तु एवम् उच्यते चेत् अत्र कथञ्चित् परिहारः कृतः, अन्यत्र समस्या आयाति। कुत्र इत्युक्ते हलन्त्यम् इति सूत्रं वर्तते, उपदेशे अन्त्यं हलित् स्यात्। तर्हि हलन्त्यम् इत्यत्र अन्त्यशब्दः यः वर्तते अवयववाची वर्तते किल, तर्हि उपदेशे अन्त्यावयवः हलः इत्संज्ञां लभते इति। एतादृश अर्थलाभात् अनुबन्धानाम् उपस्थापक अनवयवत्वपक्षे अयुंसन् इत्यादिषु यः नकारः वर्तते नकारश्च वर्तते तेषाम् अन्त्यावयवत्वाभावात् तेषां कथम् इत्संज्ञा स्यात् इति चेत् तत्र उच्यते हलन्त्यम् इत्यत्र अन्त्यशब्दः परसमीपबोधकः। अनेन किं भवति, उपदेशस्य परसमीपवर्तिनी हलः इत्संज्ञा भवति इति एतादृश अर्थः निरूप्यते। एतत् तावत् उपलक्षणं भवति, नाम अन्त्यशब्दः परसमीपबोधकः इत्युक्ते आदिनी टूडवः इत्यादिषु आदिशब्दः चूटु इत्यादिषु तत्र लक्षणया पूर्वसमीपबोधकः इति एतादृशरीत्या उच्यते। तर्हि एतावता अनुबन्धानाम् अनेकान् तत्त्वपक्षः उपस्थापितः। यद्यपि एतत् पक्षस्वीकारे लाघवं किञ्चित् अस्ति, किमित्युक्ते नानुबन्धकृतम् अनेकाल्त्वम् इत्यादि परिभाषात्रयम् अग्रे आयास्यति, तत् परिभाषात्रयं न कर्तव्यं, तथापि अन्यादृशगौरवमत्र सोढव्यम् अस्माभिः। तस्मात् तत्र भाष्ये वस्तुतस्तु एकान्ताः इत्येव न्याय्यम् इति तत्र उक्तम्। कीदृशं गौरवं सोढव्यम् इत्युक्ते षित्कित् इत्यादौ अस्माभिः समासोपपत्तये स्वसमीपोच्चारिते अनुबन्धे स्वनिरूपितम् अवयवत्वम् आरोप्यते इति एतादृशः नियमः यः स्वीकृतः स नूतनतया अङ्गीकर्तव्यः। ततः वुञ्छण् इत्यादिषु दोषवारणाय पुनः व्याख्यानकृत गौरवमपि सोढव्यम्। एवमेव सन् आट् इत्यादिषु अनुबन्धानाम् अवयवत्वाभावात् अनर्थकत्वात् तत्र प्रातिपदिकत्वाभावे समुदायात् तत्र विभक्त्युत्पत्तिः कथं वा स्यात्, तस्मात् सौत्रत्वात् विभक्तिः तत्र सिद्ध्यति अथवा साधुर्भवति इति तत्र अस्माभिः साधुत्वं तद्रीत्या कल्पनीयम्। एवमेव इदानीम् उच्यमानं हलन्त्यमित्यादिषु अन्त्यादिशब्दानां परसमीपे लक्षणा इत्यादि एतादृशगौरवादिकं तत्र भवति, तस्मात् तत्र अस्माभिः अयं पक्षः त्यज्यते, एकान्ताः इति पक्षः यः वर्तते स एव अङ्गीक्रियते। तत्र बहु समीचीनम् उक्तं भवति, मम कश्चन संशयः इत्संज्ञा भवति किल, आमाम् इत्संज्ञिकाः एव अनुबन्धाः भवन्ति वा? अनुबन्धः इत्युक्ते इत्संज्ञा, तत्र अनुबन्धशब्देन उपदेशे जनम् अनुवाचकयित् एवम् आदिनिडवः अलम्प्यं न विभक्तौ तु स्मः दशक्व तद्धिते एवं तु शः प्रत्ययस्य लोपः इति एतानि सूत्राणि प्रसिद्धानि सन्ति। सत्यं तत्र तत्र इत् इत् संज्ञा एवं केषाञ्चित् विधीयते किल, तत्र अनुबन्धः एव ते सर्वे अनुबन्धः एवम्। अत एव तत्र आदौ एव अनुबन्धशब्देन योगरूढ्या
अप्रधान अनुशब्दस्य अप्रधानम् इत्यर्थः उपरि कर्मणि घञ् इत्यादिकम् उक्तम् एवं परन्तु एतत् अपेक्षया अपि इत्संज्ञक इत्संज्ञा विधायक सूत्रमस्ति वा तस्य लोपः इत्यस्य तस्येतो लोपस्य इति वर्तते तत्र अन्यत्र तावत् इत्संज्ञा तु प्राप्नोति लशक्व तद्धिते एवं टुटु एवं तत्र शफ् प्रत्ययस्य एवं इत्यादौ हलन्त्यं प्रसिद्धमस्ति उपदेशे जननासिक इत् एतेषु स्थलेषु इत् संज्ञा विधीयते कस्यचित् कस्यचित् तदपेक्षया अन्यत् सूत्रम् अस्ति वा विधायकं सूत्रम् किमिति अञ्जलपेकं वार्तिकमस्ति इत्संज्ञा विधायक वार्तिकद्वयमस्ति सूत्रेषु एतदेव अस्ति सूत्रेषु एतदेव किल परन्तु अयम् इमं भेदं वदन्ति अनुबन्धः नाम वर्णसमाम्नाय ये अक्षराः अनूदित तत्र योजिताः तेषाम् अनुव्यवहारः इतरत्र तु ते एव खलु अत्र पुनः अनुबध्यन्ते एवम् आसज्यन्ते एवं ते आसज्यन्ते इति कृत्वा इत्संज्ञा यद्यपि उभयोः पर्यायता अस्ति परन्तु ते अनुबध्यन्ते इति कृत्वा वर्णसमाम्नाये विद्यमानानां मुख्यत्वम् अनुबन्धत्वम् एवम् परन्तु तस्य लोपः इत्यत्र तु इत्संज्ञकस्य लोपः तस्य इतः लोपः स्यात् इति तच्छब्देन तेषामेव तत् परामर्शः खलु अस्तु भोः समयः जातः धन्यवादः गुरुस्मरणं कृतं सम्यक् अनन्तरं तु कः भवति भवान् तिष्ठतु वैद्यसुब्रह्मण्य अन्ते वदामि इत्युक्तवान् अतः इदानीं के एस् कृष्णः वक्षति के एस् कृष्णः कः विषयः तस्य प्रथमान्तमुख्यविशेषकत्वं शाब्दबोधस्य अस्माकम् अत्यन्तं प्रियः विषयः तपःस्वाध्यायशुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनं श्रीगुरुभ्यो नमः हरिः ओम् अत्र समुपस्थितान् मुख्य अतिथिभूतान् तथा अध्यक्षपादांश्च सभक्तिश्रद्धं प्रणम्य अत्र प्रदत्ते विषये प्रथमान्तार्थ मुख्यविशेषकशाब्दबोधः इति विषये किञ्चिदिव विवृणोमि प्रथमतः इदं तु अवश्यं स्मरणीयं यन्मया श्रीपूज्य गुरूणां समीपे श्रीवेङ्कटरमण आचार्याणां समीपे व्याकरणशास्त्रम् अधीतं यद्यपि बहुकालं तेषां समीपे व्याकरणशास्त्रम् अधीतम् अथापि तत्र व्याकरणशास्त्रं विना न्यायशास्त्रम् अध्येतुं न शक्यते न्यायशास्त्रविषयाः अपि तैः उपदिष्टाः तदनुरोधेन इदानीं प्रदत्तविषये किञ्चिदिव अनूद्यते गुरूणां विषये एकं वक्तव्यं ते च अत्यन्तसरलाः आसन् शिष्यवत्सलाः अपि च तेषां पाठशैली तावत् गङ्गाप्रवाहवत् अतिगम्भीरा मनोज्ञा च आसीत् इदमस्ति मम भागधेयं यद् बहुकालपर्यन्तं तेषां सविधे व्याकरणमधीतम् इदानीं तु अहं विषये प्रविशामि प्रथमान्तार्थमुख्यविशेषकशाब्दबोधः इति विषयः अत्र शब्दात् जायमानः यः शाब्दबोधः तत्र शाब्दबोधे कस्य मुख्यविशेषत्वमिति महती विप्रतिपत्तिः दार्शनिकेषु वयं पश्यामः तत्र न्यायमते तावत् यथा चैत्रः तण्डुलं पचति इत्यत्र ते वदन्ति प्रथमान्तार्थ मुख्यविशेषकशाब्दबोधः अर्थात् प्रथमान्तार्थस्यैव शाब्दबोधे मुख्यं विशेष्यत्वम् इति अत्र बोधः तैः वर्ण्यते तण्डुलनिरूपित आधेयताश्रय रूपपरावृत्तिजनकतेजस्संयोगानुकूलवर्तमानकालिककृतिमान् एकत्वविशिष्टश्चैत्रः इति तैः वर्ण्यते वैयाकरणमते तावत् अत्रैव स्थले
तंडुल अभिन्न आश्रयक विकृत्यनुकूल एकचैत्राभिन्नाश्रयक वर्तमान व्यापार वर्ण्य मीमांसक मते एवञ्च वैयाकरण मते धात्वर्थ प्रधान मुख्य विशेषक शाब्दबोध मीमांसक मते तावत् कृतिरूप मुख्यार्थ विशेषक शाब्दबोध यथा चैत्रः ओदनं पचति इत्यत्र चैत्र कर्तृता वर्तमान कालिकी भावना इति बोधः तत्र या भावना अस्ति सा भावना एवम् अस्ति सामानाधिकरण्य संबंधेन एकत्व विशिष्टं यद् ओदनवृत्ति कर्मत्वं स्वनिरूपक पाकानुकूलत्व संबंधेन तद्विशिष्टा स्वनिष्ठ करणता निरूपक ओदनोद्देशकत्व संबंधेन पाक विशिष्टा स्वाश्रय ओदनवृत्ति विक्लित्ति जनक पाकानुकूलत्व संबंधेन एकत्व विशिष्टा इति एवं रीत्या तैः वर्ण्यते एवं अग्रे च इदानीं अलंकारशास्त्रे विशिष्य अलंकारशास्त्रे तावत् उभयतापि कदाचित् वैयाकरणमतं तैः आद्रियते कदाचित् न्यायमतं आद्रियते यथा तत्रैव रसगंगाधरेय उक्तं एकत्र श्लोके अमित गुणोपि पदार्थः दोषेण एकेन निन्दितो भवति निखिल रसायन राजः गंधेन उग्रेण लक्षुनैव इति कस्यचित् इदानीम् अस्मिन् श्लोके एवं बोधः वर्णितः क्रिया प्रधानम् आख्यातम् इति नये अत्र कथं बोधः इति तैः वर्णितः अमितगुणपदार्थकर्तृकम् एकदोषहेतुकं निन्दाविषयी भवनं निखिल रसायन राज लशुनकर्तृक उग्रगन्ध हेतुक निन्दाविषयी भवन अवयवकमिति बोधः अग्रैव प्रथमान्तमुख्य विशेषक बोधवादिनां तु इति स्वयं तैरेव वर्णितः उभयतापि तत्र अलङ्कारशास्त्रे बोधः वर्णितः अनन्तरं च भावप्रधानम् आख्यातमिति स्थले भावनार्थको धातुः इति तैः आश्रियते अलङ्कारशास्त्रे तत्र शङ्का क्रियते तर्हि न च वैयाकरणमतविरोधः दूषणम् इत्युक्त्वा अनन्तरं स्वतन्त्रत्वेन आलङ्कारिकतन्त्रस्य तद्विरोधस्य अदूषणत्वादित्यपि उक्तम् अन्ततस्तु प्रायः अलङ्कारशास्त्रे प्रथमान्तार्थमुख्यविशेषकबोधः अङ्गीक्रियते कदाचित् वैयाकरणमतमपि स्वीकृतं तैः इतः परम् इदानीं वेदान्तनये तावत् यथा विशिष्टाद्वैते तत्रापि न्यायपरिशुद्धिग्रन्थे सन्दर्भविशेष एवं वर्णितं तत्र मन्त्रः प्रते विष्णो अब्जचक्रे पवित्रे इति कश्चन मन्त्रः तस्मिन् मन्त्रसन्दर्भे अयं बोधः एवं वर्णितः प्रकृष्ट वह्नि सन्तप्त स्वसंयोगजन्य किरणवत्वरूपसम्बन्धप्रयोजक व्यापाराश्रयः इति बोधः वर्णितः एवं रीत्या अनेकधा विप्रतिपत्तिः अत्र विशिष्य वर्तते अथापि नैयायिकाः स्वमतम् एवम् उपस्थापयन्ति प्रथमान्तार्थ मुख्यविशेषक शाब्दबोधः इति तेषां मतं ते एवं रीत्या प्रतिपादयन्ति स्वं विषयम् आदौ तावत् इदानीं भवद्भिः नाम पूर्वपक्षिभिः यः आख्यातार्थ मुख्यप्रधानविशेषक शाब्दबोधः एवं धात्वर्थ मुख्यप्रधानकविशेष शाब्दबोधः इति यः अङ्गीकरोति सः तावत् अवश्यम् एवं मनुते यद्यद्वाक्यमस्ति तत्सर्वम् आख्यातपदोपेतं भवति इति अर्थात् क्रियापदं सर्वस्मिन्नपि वाक्ये अपेक्षितमेव इति एतदेव प्रथमतः नैयायिकाः खण्डयन्ति तत्र नैयायिकाः भाषयन्ति इदानीं पण्डितः चैत्रः इति कश्चन किञ्चित् वाक्यं वर्तते एवम् अथवा मूर्खश्चैत्रः अत्र उभयत्रापि वाक्ये बोधः भवति चैत्र मूर्खाभिन्नश्चैत्रः अथवा पण्डिताभिन्नश्चैत्रः इति बोधः अत्र बोधः समाप्तः एतावता तत्र क्रियापदस्य अपेक्षा नास्ति विद्यमानस्तु प्रथमान्तार्थ एव अतः तस्यैव मुख्यविशेष्यत्वम् एवञ्च आख्यातपदं यत्र न श्रूयते तत्र सर्वत्रापि प्रथमान्तार्थस्यैव मुख्यविशेष्यत्वं कृतम् अतः तदाश्रित्यैव सति सम्भवे सर्वत्र क्रियापदसत्त्वेऽपि तत्रैव प्रथमान्तार्थस्यैव मुख्यविशेषत्वं शाब्दबोधे भासते इति तैः वर्ण्यते एवम् अनेके प्रयोगाः तत्र सन्ति इत्यपि तैः निरूपितं यथा तत्र एकः श्लोकः शशी दिवसधूसरः विगत यौवना कामिनी सरो विगतवारिजं मुखमनक्षरं स्वाकृतेः प्रभुर्धरपरायणः सतत दुर्गत सज्जनः नृपाङ्गणगत कलः मनसि सप्त शल्यानि मे इति मे सप्त शल्यानि मनसि सन्ति तानि शल्यानि कानि इत्युक्ते शशी दिवसधूसरः इति अनन्तरं कामिनी विगत यौवन अत्र सर्वत्र वाक्यश्रवणेन अस्माकं शाब्दबोधः जायते परन्तु अत्र
क्रियापदाभावेन तत्र आख्यातार्थ प्रधान विशेषक शब्दबोधो वा अथवा धात्वर्थ प्रधान मुख्य विशेषक शब्दबोधो वा इति प्रश्न एव न घटते अतः प्रथमान्तार्थस्यैव अत्र मुख्य विशेष्यत्वं वर्तते इति एवं रीत्या क्रियापदं विनापि वाक्यं श्रूयते तत्र च वाक्ये प्रथमान्तार्थस्यैव मुख्य विशेष्यत्वं वाक्यजन्य शब्दबोधे अस्माभिः अङ्गीकर्तव्यमिति तैः नैयायिकैः प्रथमतः निरूपितम् अत्र शब्द शक्तिका प्रकाशिकाकारः पुनः तत्र आक्षिप्य कश्चन तत्र विषयः तेन प्रतिपादितः वर्तते इदानीम् अमरसिंहेन उक्तं वाक्यं नाम एतदेव सुप्तिगन्तचयो वाक्यं क्रिया वा कारकान्विता इति अमरसिंहेन प्रतिपादितम् एवञ्च यत्र क्रियाध्याहारो नापेक्षते इति उच्यते तस्य कारकत्वं कथम् उच्यते कर्तृकारकत्वं वक्तव्यं खलु प्रथमान्तस्य यत्र क्रियावासपदा केवलं प्रथमान्तपदस्यैव प्रयोगः तत्र क्रियायाः अपेक्षा नास्ति इति उच्यते खलु तस्य कार प्रथमान्तं विभक्तिं साधयितुं वक्तव्यं खलु कारकत्वं कथम् उच्यते क्रियापद अध्याहारः नापेक्षितः पदाध्यारः अर्थानुसन्धानं तु अस्ति तथा नास्ति बिल्वेश्वरभागः अयं प्रश्नः मया एतावत्पर्यन्तं न श्रुतः परन्तु समीचीनप्रश्नः अयं तत्र किं भवति नैयायिकमते कर्तृकारकत्वं तत्र न स्वीक्रियते चै पण्डितश्चैत्रः इत्यत्र कारकत्वं न स्वीक्रियते क्रिया क्रियासाधुव्याहारे एव कारकत्वं भवति अतः इदानीं कारकत्वमेव नास्ति कारकत्वं नास्ति अभिनयिकभिन्नाः एव सर्वे तत्र कारकत्वं प्रथमायाः अपि कारकविभक्तित्वं सम्पादयति सत्यं प्रथमायाः कारकविभक्तित्वम् अस्ति इति वदन्ति सर्वे भाटरहस्ये तत्र अभिहिते प्रथमा इत्यपि उक्तम् अभिहितकारकवाचिनि प्रथमा इत्येव कात्यायनमतमपि उक्तमस्ति अभिहिते प्रथमा इति वार्तिकं किल अभिहितकारकवाचिनी प्रथमा इति तत्र उक्तमस्ति तत्र वदन्तु अतः नैयायिकमते अनन्तरं एते वदन्ति किल तर्हि पण्डितश्चैत्रः इत्यनुरोधेन सर्वत्र प्रथमान्तार्थः मुख्यविशेषः इत्युक्तौ पाकं करोति अथवा ओदनं पचति इत्यत्र प्रथमान्तपदं नास्ति तदनुरोधेन सर्वत्र आख्यातार्थः मुख्यविशेषः इति कुतः न उच्यते कृष्णमहाभागः तस्य समाधानं किमपि दृष्टं वा आचार्य मया एके अल्पा जिज्ञासा यत्र आख्यातपदं पण्डितश्चैत्रः इत्यत्र आख्यातपदं नापेक्षते इति वदन्ति खलु एवं यत्र प्रमाणान्तरेण सत्ता निश्चिता खलु तदा एव क्रियाध्यारः इदानीं तस्य सत्ता निश्चिता न चेत् तदा क्रियाध्याहारः नापेक्षितः अस्थिर्भवन्ति परः अप्रयुज्यमानोऽप्यस्ति इति तत्र इदं निरुक्तं तु अनुवादकम् इति नैयायिकैः स्वीक्रियते एवमेव भवन्ति इति लटः प्राचां संज्ञा एवमेव लडन्तः असुधातुः तत्र अध्याह्रियते इति तु तस्य भवन्ति इति लटः प्राचां संज्ञा इति तु नैयायि तत्र तु रीतिः वर्तते नाम पण्डितश्चैत्र अस्ति इति वक्तव्यं वस्तुतः तथा सति अधुना वैयाकरणानां मतं न खण्डितं भवति यतोहि वैयाकरणैः तिङन्तस्थले एव व्यापारमुख्यविशेषकः शाब्दबोधः अङ्गीक्रियते इदं तु चैत्रः पण्डितः इति तिङन्तस्थलं न भवति यथा देवदत्तः पाचकः इत्यादौ कृत् प्रत्ययार्थ आश्रय मुख्य विशेष्यकः वैयाकरणैरपि तत्र बोधः अङ्गीक्रियते सत्यं तदेव तदवदेव चैत्रः पण्डितः यदि तिङन्तपदस्य अध्याहारः न भवति तर्हि इदं तिङन्तस्थलं न जातम् इति कृत्वा अत्रापि व्यापारमुख्यविशेष्यक शाब्दबोधः अत एव सुप्तिङन्तचयो वाक्यम् इत्यस्य विवरणं कुर्वता नागेशभट्टेन आचार्येण सुबन्तचयः तिङन्तचयः सुप्तिङन्तचयः इत्युक्तं सुबन्तचयस्य उदाहरणं पण्डितश्चैत्रः इति तत्र परन्तु अस्थिर्भवन्ति परः इत्यस्ति किल इति चेत् सर्वं वाक्यं क्रियायां परिसमाप्यते
क्रिया प्रधानम आख्यातम इत्यादि वाक्यम यत्र उभे भाव प्रधाने भवतः इति उत्तरत्र निरुक्त भाष्यम अस्ति तत्र नैयायिकैः उच्यते अयम अंशः कः सूक्ष्मांशः इदं तु अनुवादकम् इति उच्यते नैयायिकैः अस्थिर्भवति परा इति किल इदं समापयामि इदम् अनुवादकम् इत्युच्यते इदं निरुक्तं कथमस्ति अनुवादकत्वम् इति चेत् तैः उच्यते सर्वत्र अस्ति इति अध्याहर्तुं न शक्यते तत्र कल्कि म्लेच्छान्तकः त्रयः कालाः त्रयः कालाः इति अनन्तरं वैद्ये भवान् टाप् अस्ति मदपेक्षया त्रय तत्र मया एव सत्यं तत्र किं भवति कल्कि म्लेच्छान्तकः अस्ति इति वक्तुं न शक्यते भविष्यति इति वक्तव्यं तर्हि अस्तु तत्र भविष्यति इति अध्याहारः क्रियते इत्युक्तौ त्रयः कालाः इत्यत्र किम् अध्याः क्रियते अस्ति सन्ति इति वा भविष्यन्ति इति वा इत्यादिकं तत्र विचारितमस्ति अतः प्रायः क्रियासहितमेव प्रयुज्यते इति मत्वा अस्थिर्भवन्ति परः इति प्रयुक्तं कात्यायनेन इति नैयायिकानां प्रक्रिया तद्युक्तं वा न वा इति भवन्तः विमृशन्तु नैयायिकां सत्यम् आचार्याः किन्तु धात्वर्थ मुख्य विशेषक शब्द बोधः वैयाकरणैः स्वीक्रियते यत्र धातु प्रयोगः न भवति तत्र तु चैत्रः पाचकः इत्यादौ धात्वर्थ मुख्य विशेषकः शब्द बोधस्तु न भवति तत्र चैत्राभिन्न पाकाश्रयः अयमेव बोधः एवम् अर्थ आश्रय मुख्य विशेषक एव बोधः सत्यं तत्र तु मया एकः प्रश्नः कृतः कृष्णमहाभागस्य पचति ओदनं पचति तनुरोधेन कुतः आख्यातार्थः मुख्यविशेषः सर्वत्र न भवतु इत्येत् नैयायिकैः इदमेव उच्यते सति सम्भवे प्रथमान्तार्थः मुख्यविशेषः इत्युच्यते व्युत्पत्तिवादे वाक्यमस्ति आख्यातार्थ मुख्यविशेषकस्यापि बोधस्य सम्भवात् द्वितीयायां वर्तते अनन्तरं चतुर्थ्यां वर्तते नहि सर्वत्र प्रथमान्तार्थस्य मुख्यविशेषत्वनियमः येषोऽर्घः शिवाय नमः इत्यत्र वाक्ये व्याख्याने उच्यते नहि निपातार्थस्यापि मुख्यविशेषत्वसम्भवात् अस्तु भो सः वदतु तेन केनचित् क्रमेण उच्यते कृष्णमहाभागः कृष्णमहाभागेन केनचित् क्रमेण उच्यते उच्यतां समापयतु अन्ततस्तु अत्र नैयायिकमते प्रथमान्तार्थ मुख्यविशेषक शाब्दबोध एव अत्र निर्बन्धः नास्ति सति सम्भवे प्रथमान्तार्थ मुख्यविशेषक शाब्दबोधः इति अत एव तत्र व्युत्पत्तिवादे अत एव यत्र समानविभक्तिकं विशेषवाचकपदं निपातपदं वा नास्ति तत्र प्रथमान्तार्थस्य विशेषवाचकसामग्र्यभावात् असौ मुख्यविशेषतया भासते इति एवं रीत्या विवृतम् भावाख्यातस्थले तावत् चैत्रेण सुख्यते विशेष प्रथमान्तार्थस्य मुख्यविशेषसामग्र्यभावात् इत्यस्य कोऽर्थः प्रथमान्तार्थं प्रति यो मुख्यविशेषः तद्भासकसामग्री नास्ति इत्यर्थः इति मया गृहीतात् अनन्तरं कः भाषते धन्यवादः भो नमस्कार मणिग्रन्थः समवायः इति विषयम् अधिकृत्य रामकृष्णः इदानीं स्वविषयमण्डलं मया न दृष्टः पूर्वं सामान्यकृष्णः इदानीं विशिष्टकृष्णः रामकृष्णः विशिष्टशुद्धयोः विद्यापीठीययोः उभावपि एव असोपि विद्यापीठीयः एव एवं तत्रैव अधीयानः एवम् इदानीम् अध्यापकत्वेन तत्र ते सन्ति किञ्चित् मुखं प्रदर्शयतु तदादौ कर्णाटकसंस्कृतविश्वविद्यालयस्य कुलपतिवर्यान् पूज्यान् देवनाथाचार्यान् प्रणम्य अन्यांश्च उपस्थितान् अन्यांश्च विदुषः प्रणम्य मणिग्रन्थोक्तदिशा समवायः इति विषयमधिकृत्य किञ्चिदिव उपस्थापयामि तत्र मम इदं भागधेयं गुरूणां वेङ्कटरमणाचार्याणां निकटे न्यायशास्त्रमध्येतुम् अवकाशः लब्धः अद्य च वाक्यार्थोपस्थापने
अस्मिन् सन्दर्भे अवकाशः लब्धः इति मम तु यद्यपि समग्रं न्यायशास्त्रं तेषां सविधे अध्येतव्यम् इति मनसि आसीत् परन्तु न जातम् अतः मनसि खेदः अस्ति चलक्षणीपर्यन्तं तावत् तेषां सविधे मया अधीतम् अस्तु इदानीं साक्षात् विषयं प्रविशामि तत्र मणिग्रन्थोक्तदिशा इदानीं समवायः तत्र यथा निरूपितः तथा मया निरूप्यते तत्र समवायवादः एवम् आरब्धः अस्ति पूर्वं सन्निकर्षवादः तत्र प्रस्तुतः संयोगः समवायः समवेतसमवायः एवं संयुक्तसमवेतसमवायः समवायः समवेतसमवायः इत्येवं रीत्या समवायस्वरूपः सन्निकर्षः समवायघटिताश्च सन्निकर्षाः तत्र निरूपिताः अत्र समवायवादे आरम्भे एवं तत्र आक्षिप्यते इदानीं समवाय एव एतावता न सिद्धः तत्कथं समवायस्य प्रत्यासत्यत्वम् अथवा समवायघटितस्य कथं प्रत्यासत्यत्वं वक्तुं शक्यते इति आक्षिप्यते अत्र आदौ एवं विप्रतिपत्तिः प्रदर्शिता अस्ति नीलोघटः इत्याद्यनुभवः विशेषणविशेष्यसम्बन्धविषयो न वा इति अत्र पूर्वपक्षिणः भवन्ति मीमांसकाः भाट्टाः एते तावत् विशेषणविशेष्यस्वरूपापेक्षया अतिरिक्तं सम्बन्धं नाङ्गीकुर्वन्ति नैयायिकास्तावत् विशेषणविशेष्यस्वरूपापेक्षया अतिरिक्तः सम्बन्धः अस्यां प्रतीतौ भासते इति स्वीकुर्वन्ति तदा तु तत्र एवं मीमांसकैः पृच्छ्यते किं समवायविषये इदानीं किं प्रमाणम् उच्यते नैयायिकैः तत्र मणिग्रन्थे आदौ प्रत्यक्षमेव प्रमाणम् इति आदौ कथयन्ति अनन्तरम् अनुमानं प्रमाणम् इति कथयन्ति तदुभयमपि खण्ड्यते मीमांसकैः प्रथमतः प्रत्यक्षं प्रमाणं वक्तव्यं चेत् कीदृशं प्रत्यक्षं प्रमाणमिति वक्तव्यं गुणविशिष्टबुद्धिः क्रियाविशिष्टबुद्धिः जातिविशिष्टबुद्धिः तत्र प्रमाणम् इति नीरोघटः इत्यनुभवः एवम् अयङ्घटः इत्यनुभवः घटश्चलति इत्यनुभवः एव तत्र समवायविषये प्रमाणम् इति वक्तव्यम् एवञ्च तेषाम् एवं कथयतः नैयायिकस्य अयमाशयः अत्र सर्वत्र गुणतद्वतोः क्रियातद्वतोः एवं जातितद्वतोः मिथः सम्बद्धतया अनुभवः अस्ति असम्बद्धस्वरूपद्वये कदापि विशिष्टप्रतीतिर्वा विशिष्टव्यवहारो वा न जायते सम्बद्धस्वर यतः अत्र विशिष्टप्रतीतिर्जायमाना अस्ति विशिष्टप्रतीतिः विशिष्टव्यवहारश्च क्रियमाणः अस्ति अत एव विशेषणविशेष्यस्वरूपापेक्षया कश्चन अतिरिक्तः सम्बन्धः अत्र अस्ति इति विशेषणविशेष्ययोः कश्चन सम्बन्धः अस्ति इति स्वीकर्तव्यम् इति नैयायिकानाम् आशयः अत्र मीमांसकैः एवं खण्डनं कृतम् इदानीं सम्बन्धानुभवे तत्र समवायः कथं भासते केन रूपेण भासते इति विकल्प्य तैः खण्डितं विशेषणतया भासते वा विशेष्यतया भासते वा स्वरूपतः भासते वा इति इदानीं विशेषणतया भासते इति तु वक्तुं न शक्यते कुतः विशिष्टज्ञानं प्रति तु विशेषणज्ञानं कारणम् अतः पूर्वं समवायस्य एतादृशविशिष्टबुद्धेः प्राक् समवायस्य ज्ञानमेव नास्ति अतः विशिष्टबुद्धिस्तु न स्यात् अतः समवायस्य विशेषणतया भानं तु न भवति किञ्च अनुभवविरोधोऽपि भवति यतोहि अत्र रूपवदिदम् अथवा नीलोघटः इत्येव अनुभवः अस्ति तत्र नीलरूपादेः एव विशेषणतया अनुभवः अस्ति अनुभवविरोधोऽपि भवति इति दोषद्वयं किञ्च यथा यदि समवायस्य विशेषणतया भानं स्यात् यथा संयोगिनौ इति इमौ संयोगिनौ इति संयोगविशिष्टविषयिणी प्रतीतिर्जायते तद्वत् इमौ समवायिनौ इति समवायविशिष्टविषयिणी प्रतीतिरपि स्यादिति आपाद्यते इति अयमेकः दोषः भवति अतः समवायस्य विशेषणतया भानं नास्ति विशेष्यतयापि भानं न भवितुमर्हति कुतः विशेष्यतया यदि भानं स्यात् तर्हि तत्र अनयोस्समवायः इति प्रतीतिः स्यात् तथा तु अनुभवः नास्ति किन्तु अत्र रूपवदिदम् इत्यत्र इदं पदार्थः एव तत्र विशेष्यतया भासते इति कृत्वा अत्रापि दोषद्वयम् अतः विशेष्यतयापि तस्य भानं नास्ति स्वरूपतः भानम् इत्यपि वक्तुं न शक्यते यदि स्वरूपतः भानं स्यात् तर्हि समवायं जानामि इति अनुव्यवसायः स्यात् तथा तु नास्ति इति कृत्वा प्रकृते स्वरूपतः भानम् इत्यपि वक्तुं न शक्यते एवञ्च समवायविषये प्रत्यक्षं प्रमाणम् इति वक्तुं न शक्यते
इति खण्ड्यते तदुपरि अत्र नैयायिकः वदति नास्ति अनुमानमेव तत्र प्रमाणम् इत्युच्यते कीदृशम् अनुमानम् अत्र यद्यपि अनुमानत्रयम् उक्तमस्ति मणिग्रन्थे अनुमानत्रयम् अनूद्य तत् मीमांसकैः खण्ड्यते अन्ततो गत्वा पुनः अनुमानमेव प्रमाणम् इति समाहितमस्ति तत्र मया केवलं प्रथमम् अनुमानं स्वीक्रियते अत्र नीलोघटः इत्याद्यनुभवः विशेषणविशेष्यसम्बन्धविषयः विशिष्टबुद्धित्वात् दण्डीपुरुषः इति बुद्धिवत् इत्यनुमानं तत्र प्रमाणयन्ति नैयायिकाः तत्र विशिष्टबुद्धौ विशिष्टबुद्धित्वमस्ति विशेषणविशेष्ययोः कञ्चन सम्बन्धमवगाहते इयं प्रतीतिः स च सम्बन्धः संयोगः एवं पक्षे नीलोघटः इत्यनुभवे विशिष्टबुद्धित्वमस्ति तत्र विशेषणविशेष्ययोः कश्चन सम्बन्धः अवगाह्यते अनया प्रतीत्या स च सम्बन्धः संयोगः न भवितुमर्हति द्रव्यजोरेव संयोगात् अतः स च सम्बन्धः समवायः इति सिद्ध्यति इत्येवं रीत्या तत्र नैयायिकैः उच्यते अत्र मीमांसकाः व्यभिचारम् उद्धापयन्ति अयं हेतुः व्यभिचारी भवति इति कुत्र व्यभिचारः इत्युक्ते अघटं भूतलम् एवं ज्ञातोघटः इष्टोघटः कृतोघटः इत्यादिषु प्रतीतिषु तत्र व्यभिचारो भवति यतोहि अघटं भूतलम् इत्यत्र विशिष्टबुद्धित्वमस्ति घटाभावद्भूतलम् इत्यर्थः विशिष्टबुद्धित्वमस्ति विशेषणविशेष्यसम्बन्धविषयकत्वं नास्ति नाम विशेषणविशेष्यस्वरूपापेक्षया अतिरिक्तसम्बन्धं नावगाहति अतः अतिरिक्तसम्बन्धविषयकत्वम् अत्र नास्ति इति कृत्वा साध्याभाववति अस्यां प्रतीतौ हेतोस्सत्वात् तत्र अयं हेतुः व्यभिचारी भवति इति मीमांसकैः एवं व्यभिचारः अत्र उद्भावितः घटाभाववद्भूतलम् इत्यत्र व्यभिचारदोषप्रदर्शितः खलु एवमेव अघटो भूतलम् इति एवमेवं किमर्थम् अघटो भूतलम् इत्येव स्वीकर्तव्यं घटाभाववद् इत्यपि अनयोर्भेदः अस्ति किमपि विशेषतात्पर्यम् अस्ति वा विशेषतात्पर्यं तत्र एवं न विद्यते घटः घटः इति स्वीक्रियते चेत् भेदः भवति खलु इदानीम् अत्र न विद्यते घटः यत्र तत् स्वीकृतमस्ति नञ् तत्पुरुषसमासः एवं नञ् तत्पुरुषसमासः स्वीकृतः अस्ति इदानीं भवदुक्ते वाक्ये अघटो भूतलम् इत्यत्र व्यभिचारदोषः इत्युक्तम् अघटं भूतलं किल अघटं भूतलम् इति घटं भूतलम् इति तर्हि अघटं भूतलं घटाभावद्भूतलं किमर्थं घटाभावद्भूतलम् इत्येव नोच्यते इति प्रश्नस्य तात्पर्यम् अर्थात् तादृशपदप्रयोगे किमपि विशेषतात्पर्यमस्ति वा इति साक्षात् एवं मणिग्रन्थे एवं घटाभावद्भूतलमित्येव वक्तुं शक्यते खलु इति खलु विशेषतात्पर्यं तु किं स्यात् अघटं भूतलमिति निर्देशः कृतः तत्र एवम् अघटं भूतलम् इत्यत्र तत्र व्यभिचारः अत्र नैयायिकैः एवं परिह्रियते बाधकाभाव इदानीम् अस्माभिः हेतौ बाधकाभावः विशेषणतया दीयते बाधकाभावविशिष्टविशिष्टप्रतीतित्वं हेतुः इत्युच्यते प्रकृते इदानीम् अघटं भूतलम् इत्यत्र अतिरिक्तसम्बन्धविषयकत्वे बाधकमस्ति कुतः घटाभावभूतलयोर्वा ज्ञानघटयोर्वा तत्र अतिरिक्तः सम्बन्धः कः स्वीकर्तव्यः संयोगस्तु स्वीकर्तुं न शक्यते गुणगुणिनोः अभावघटयोः एवं ज्ञानघटयोः तत्र संयोगः बाधितः संयोगस्तु द्रव्योरेव भवति समवायस्तु समवायः अपि स्वीकर्तुं न शक्यते अयुतसिद्धयोः एव समवायः अतः अतिरिक्तसम्बन्धविषयकत्वे बाधकमस्ति अतः बाधकविशिष्टविशिष्टप्रतीतित्वमेव अस्ति बाधकाभावविशिष्टविशिष्टप्रतीतित्वं तत्र नास्ति अतः हेतुर्नास्ति इति कृत्वा एतादृशविशिष्टहेतोः अभावात् व्यभिचारः नास्ति इति एवं रीत्या तत्र व्यभिचारः नैयायिकैः परिह्रियते परन्तु अत्र मीमांसकाः एवं दोषम् उद्भावयन्ति यदि एवं रीत्या बाधकाभावं निवेश्य विशेषणतया यदि व्यभिचारः परिह्रियेत तर्हि दोषद्वयं भवति प्रथमः दोषः भवति व्यर्थविशेष्यता यतोहि बाधकाभावः यदि हेतुघटकः तर्हि अन्यद्दलं व्यर्थं स्यात् तद्दलं व्यर्थमेव स्यात् विशिष्टप्रतीतित्वं कुतः व्यर्थम् इदानीम् अघटं भूतलम् इत्यत्र विशिष्टप्रतीतित्वे सत्यपि बाधकसत्त्वमात्रेण अतिरिक्तसम्बन्धविषयकत्वं न स्वीक्रियते भवता तर्हि पक्षेपि नीलोघटः इत्यनुभवेपि विशिष्टप्रतीतित्वमस्ति अथापि तत्र बाधकाभावमात्रेणैव अतिरिक्तसम्बन्धविषयकत्वं स्वीक्रियतां विशिष्टप्रतीतित्वं तु अनपेक्षितमेव
इत्येवं विशिष्ट प्रतीतित्वरूपं यद् दलमस्ति विशेष्यभूतं दलं तद्यर्थं भवति इति व्यर्थ विशेषता एकः दोषः अत्र किञ्च यदि बाधकाभावमात्रे बाधकाभावेन यदि समवायविषयकत्वं साध्यते तर्हि साधकाभावेन समवायविषयकत्वं नास्ति इत्यपि साधयितुं शक्यते एवञ्च नीलोघटः इत्याद्यनुभवः समवायविषयकः न भवति कुतः बाधकाभावादित्यपि वक्तुं शक्यते अतः प्रतिपक्षानुमानं पूर्वोक्तः यः हेतुः भवतां हेतुः सः सप्रतिपक्षितो भवति अतः तत्रैव मणिग्रन्थे एवमुक्तं बाधकाभावस्य साधकत्ववत् साधकाभावस्य बाधकत्वात् इत्युक्तं मणिग्रन्थे एवञ्च किं भवति नीलोघटः इत्याद्यनुभवः सः समवायविषयको न वा इति संशयो भवति अतः समवायविषयकाभावमात्रेण साध्यते साधकाभावात् भवतः सत्प्रतिपक्षः उच्यते बाधकाभाव एव साधकः तर्हि साधकाभावः कथं बाधकाभावः एव साधकः एवं तत् समवायसाधकः भवति बाधकाभावः कुतः समवायसाधकः एवं बाधकाभावः एव साधकः इति स्वीक्रियते एवं समवायसाधकः यैस्तु बाधकाभावे सति विशिष्टप्रत्ययत्वादि उच्यमाने विशेष्यस्य अव्यावर्तकत्वम् उच्यते तेषां पक्षे बाधकाभाव एव साधकः तर्हि साधकाभावेन सत्प्रतिपक्षः कथं वक्तुं शक्यते इत्यपि कश्चन प्रश्नः कर्तुं शक्यते अत्र न परन्तु साधकाभावः कस्मिन् समवायविषये बाधकाभाव इति शब्दस्य अर्थः हेत्वाभासरहितत्वं हेत्वाभासरहितत्वं तर्हि तु साधकं नास्ति इति वक्तुं शक्यते अस्तु भो समापयतु अत्र एवम् उक्त्वा अतः अयमेकः दोषः भवति सत्प्रतिपक्षितत्वमपि भवति हेतोः इति इत्युक्तम् एतदुपरि पुनः नैयायिकः वदति न अस्माभिः बाधकाभावः अत्र विशेषणतया न दीयते समवायविषयकप्रतीतित्वादित्येव हेतुः क्रियते एवं सति व्यर्थविशेष्यतापि नास्ति अघटं भूतलम् इत्यत्र व्यभिचारोऽपि नास्ति एवं हेत्वसिद्धिर्भवति यतोहि समवायस्तु एतावता एतदनुमानात् प्राक् न सिद्धः इति कृत्वा समवायविषयकप्रतीतित्वरूपहेतुः अत्र असिद्धः भवति न समवायविषयकप्रतीतित्वं तत्र नीलोघटः इत्यनुभवे अस्ति इति यदि स्वीक्रियेत तर्हि अन्योन्याश्रयः यतोहि अनेन अनुमानेन समवायसिद्धौ किं भवति नीलोघटः इत्यनुभवस्य समवायविषयकप्रतीतित्वम् अस्ति इति सिद्ध्यति तेन हेतुना तत्र स्वरूपासिद्धिर्नास्ति इति कृत्वा तेन हेतुना नीलोघटः इत्यनुभावस्य समवायविषयकत्वम् अस्ति इति सिद्ध्यति एवं रीत्या तत्र अन्योन्याश्रयः भवति इत्यपि उक्तं तदुपरि तत्र एवं नैयायिकैः उच्यते अघटं भूतलम् इत्यत्र न इदानीम् अस्माभिः समवायविषयकप्रतीतित्वम् इत्यपि न हेतुः क्रियते विशिष्टप्रतीतित्वात् इति विशिष्टप्रतीतित्वमेव हेतुः परन्तु अघटं भूतलम् इत्यत्र व्यभिचारः इदानीं साध्याभाववति हेतोः सत्त्वाद् व्यभिचारः इत्युक्तम् अस्माभिरुच्यते साध्यमेव अस्ति इत्युच्यते इदानीं नीलोघट अघटं भूतलम् इत्यत्र नाम विशेषणविशेष्यस्वरूपापेक्षया अतिरिक्तसम्बन्ध विषयकत्वमेव तत्र अस्ति इति स्वीक्रियते साध्यमेव अस्ति इति स्वीक्रियते अतः व्यभिचारो नास्ति इत्येवं परिहरन्ति नैयायिकाः तर्हि परन्तु तर्हि अतिरिक्तसम्बन्धविषयकत्वं स्वीक्रियते चेत् तर्हि घटाभावभूतलयोः अतिरिक्तः सम्बन्धः अङ्गीकृतो भवति खलु इत्युक्ते नैयायिकाः वदन्ति इयं प्रतीतिः भ्रमरूपा इति कथयन्ति भ्रमरूपत्वं कुतः स्वीक्रियते इत्युक्ते बाधकसद्भावादेव बाधकसत्त्वादेव अस्याः प्रतीतेः भ्रमरूपत्वं स्वीकृत्य तत्र साध्यमस्ति इति उक्त्वा व्यभिचारः एवं रीत्या परिह्रियते इति नैयायिकाः कथयन्ति तत्र मीमांसकैः अयं दोषः उद्भावितः यदि भ्रमरूपत्वं स्वीक्रियते अघटं भूतलम् इति प्रतीयते भावः नास्ति इत्येव आयात् यथा शुक्तौ इदं रजतमिति ज्ञानं भ्रमरूपम् अयतार्थमित्यस्य कः अर्थः शुक्तौ रजतं नास्ति इत्यर्थः तादात्म्येन रजतं नास्ति अथवा समवायेन रजतत्वं नास्ति इत्येव अर्थः तद्वत् अघटं भूतलमिति प्रतीतेः यदि भ्रमरूपत्वं स्वीक्रियते तर्हि तत्र घटाभावो नास्ति इत्येव आयातम् एवं घटो ज्ञातः इत्यत्र तस्याः प्रतीतेः भ्रमरूपत्वं स्वीक्रियते चेत् तत्र ज्ञातत्वं नास्ति इत्येव आयातम् अस्तु इष्टापत्तिः इति वक्तुं न शक्यते कुतः प्रमात्मकप्रतीतिजन्यः यः व्यवहारः
अघटं भूतलं घटो ज्ञातः इत्यादि व्यवहाराः तत्र लुप्यन्ते अतः व्यवहार लोपो भवति इति कृत्वा एव इष्टापत्तिः न कर्तुं शक्यते व्यवहारस्य अबाधे तद्हेतुभूत ज्ञानस्य अप्रमात्तं वक्तुं न शक्यते हा वक्तुं न शक्यते इत्येवं रीत्या तैः मीमांसकैः दोषः उद्भाव्यते किञ्च अत्र मीमांसकाः एवम् इदमनुमानं खण्डयन्ति तत्र साध्ये साध्यमस्ति सम्बन्धविषयकत्वं सम्बन्धविषयकत्वं साध्यमस्ति अत्र सम्बन्धः कः इति विकल्प्य मीमांसकैः एवं खण्ड्यते अत्र सम्बन्धः अत्र संयोगः इत्युच्यते वा समवायो वा संयोगसमवाय अन्यतरो वा सम्बन्धमात्रं वा अथवा अविशिष्टधीव्यावृत्तविशिष्टधीनियामको वा अथवा सम्बन्धिभिन्न अविशिष्टधीव्यावृत्तविशिष्टधीनियामको वा इति विकल्प्य खण्ड्यते अविशिष्टधीव्यावृत्तविशिष्टधीनियामकः अत्र अविशिष्टधीः इत्यस्य निर्विकल्पकज्ञानमित्यर्थः तद्व्यावृत्तविशिष्टधीः इत्युक्ते सविकल्पकज्ञानं तन्नियामकः सम्बन्धः इत्यर्थः नियामकत्वम् अविशिष्टधीव्यावृत्तं यत् विशिष्टधीनियामकत्वं व्यावृत्तं नाम आवृत्ति एवमेवं व्यावृत्तशब्दस्य आवृत्ति अविद्यमानम् इत्यर्थः अविशिष्टव्यावृत्त इत्यस्य अविशिष्टधीव्यावृत्त इत्यर्थः अविशिष्टव्यावृत्त अविशिष्टज्ञाने अविशिष्टज्ञाने निर्विकल्पके अविद्यमानं यत् विशिष्टधीनियामकत्वं तद्वान् सम्बन्धः तद्वान् सम्बन्धः समवायः व्यावृत्तत्वं तद् नियामकत्वे एव नियामकत्वे एव एवञ्च एवं विकल्प्य तैः खण्डितः संयोगः इति तु वक्तुं न शक्यते कुतः द्रव्ययोरेव संयोगः गुणगुणयोः संयोगः बाधितः समवायस्तु अप्रसिद्धा अप्रसिद्धविशेषणता भवति संयोगसमवाय अन्यतरा इत्यपि वक्तुं न शक्यते पूर्वोक्तदोषः लगति एवं सम्बन्धमात्रमत्र साध्यते इत्यपि वक्तुं न शक्यते कुतः सिद्धसाधनं भवति यतोहि विशेषणविशेष्ययोः ज्ञाप्यज्ञापकभावरूपः सम्बन्धः भवति नीलादिज्ञापकः भवति घटः घटज्ञाप्यः भवति नीलादिः अतः ज्ञाप्यज्ञापकभावरूपसम्बन्धमादाय तत्र सिद्धसाधनं भवति तत्तु सिद्धमेव विशेषणविशेष्ययोः अस्ति इति तत् पुनः यदि अनुमानेन साध्यते तर्हि सिद्धसाधनं भवति इति दोषः तर्हि अविशिष्टधीव्यावृत्त बहु विलम्बः भवति समापयतु समापयामि तत्र एवं विकल्प्य तैः खण्डितमस्ति अन्ततो गत्वा सिद्धान्ते एवं पूर्वपक्षग्रन्थः अस्ति सिद्धान्ते तावत् एवम् अनुमानद्वयम् अन्ततो गत्वा मणिकारेण अनुमानमेव तत्र प्रमाणम् इति समाहितं तत्र अनुमानद्वयम् अभिप्रेतमस्ति एकं तु गुणक्रियाजातिविशिष्टबुद्धयः विशेषणसम्बन्धविषयाः विशिष्टबुद्धित्वात् नीलोघटः इति बुद्धिवत् दण्डीपुरुषः इति बुद्धिवत् इत्येकं द्वितीयमस्ति तत्र विशेषणसम्बन्धनिमित्तकत्वं साध्यं प्रथमानुमाने विशेषणसम्बन्धविषयकत्वं द्वितीयानुमाने विशेषणसम्बन्धनिमित्तकत्वम् अत्र साध्यम् अनयोर्भेदम् उक्त्वा समापयतु एवम् अत्र तदेव द्वितीये एवं भवति विशेषणसम्बन्धत्वावच्छिन्नं कारणं भवति अत्र अनुगतकार्यकारणभावः स्वीकृतः अस्ति विशिष्टसाक्षात्कारत्वावच्छिन्नं प्रति विशेषणसम्बन्धत्वावच्छिन्नं तत्र कारणं भवति इति कुतः अनुगत तदेव अनेन अनुमानेन सिद्ध्यन्यः समवायः अस्ति स च पक्षधर्मताबलात् एकः सिद्ध्यति इत्युक्तं पक्षधर्मताबलात् तर्हि स्वरूपसम्बन्धः अत्र कुतः स्वीकर्तुं न शक्यते कुतः पक्षधर्मताबलादित्यस्य कोऽर्थः तदेव यथा अस्माकं पर्वतोवह्निमान् धूमार् इत्यत्र महानसः दृष्टान्तः भवति तत्र महानसीयवह्निरेव अस्ति इति कृत्वा पक्षेपि महानसीयवह्नेः एव सिद्धिर्भवतु इत्यापत्तु तत्र एवमुच्यते न पर्वतीयधूमरूपहेतोः पक्षवृत्तित्वबलात् पर्वतीयवह्निरेव सिद्ध्यति अपर्वतीयवह्निः नास्ति इति यथा उच्यते सिद्ध्यतः वह्नेः महानसीयत्वे लाघवम् इति खलु उच्यते महानसीयवह्निः न सिद्ध्यति इति भवद्भिः उच्यते कथं पर्वते न सिद्ध्यति पर्वते एव सिद्ध्यतः वह्नेः महानसीयत्वे लाघवम् इति किल वदन्ति पर्वतीयत्वे महानसीयत्वे इत्येव उच्यते पर्वतीयत्वे इति न तर्हि महानसीयत्व महानसीयवह्नि सिद्ध्येति इति कथम् आपत्ति क्रियते नैयायिकानाम् इष्टमेव किल सिद्ध्यतः वह्नेः महानसीयत्वे लाघवम्
पक्षधर्मता बलात् पर्वतीय वन्य सिद्ध्यति इति भवन्तः वदन्ति तत् कथम् एवमपि वाक्यं वर्तते किल सिद्ध्यता वन्ये महानसीयत्वे नागमम् अनेन तस्य आशयः एवमेव अस्ति महानसादौ येषां वह्नीनां व्यापकत्वं गृहीतम् अस्ति सिद्ध्यति इत्यर्थः वह्नित्वेन रूपेण महानसीयत्वे लाघवम् इत्यस्य अर्थः महानसीयत्ववेषेण वह्नि सिद्ध्यति इति न वह्नित्वेन सामान्येन आकारेण वह्नि सिद्ध्यति पक्षधर्मता बलात् नाम पक्षे आचार्य लाघवम् अस्ति वा तत्र किमपि लाघवम् अस्ति किल वह्नित्वेन रूपेण सिद्ध्यति इत्युक्ते लाघवम् पर्वतीयवह्नित्वेन सिद्ध्यति चेत् विशिष्टवह्नि साधनीयः भवति किल विशिष्टवह्निः साधनीयः तर्हि महानस्वावचनं सिद्ध्यति वह्नित्वावचनं सिद्ध्यति तत्र पर्वतसम्बन्धे पक्षधर्मता इत्यस्य अर्थः धूम पक्षधर्मत्वं धूमे वर्तमानम् अत्र न गृह्यते पक्षधर्मता नाम पक्षे पर्वते सम्बन्धः अस्य साध्यस्य सिद्ध्यतः वर्तते इति कृत्वा तत्र पर्वतीयत्वमपि सिद्ध्यति इति अत्र हेतोः पक्षवृत्तित्वम् इति नार्थो वा अत्र तु नार्थः पक्षधर्मता बलात् सिद्ध्यति इति वदन्ति किल एवमेवं पक्षधर्मता बल ईश्वरानुमानेपि पक्षधर्मता बलात् लिखन्ति पक्षधर्मता बलात् इत्यस्य व्याख्यानम् एवं कुर्वन्ति कार्यत्वं क्षित्यङ्करादिषु पक्षेषु यत् कार्यत्वं तद्बलात् सिद्ध्यत् कृतिजन्यत्वं सर्वविषयककृतिजन्यत्वं सर्वविषयकज्ञानजन्यत्वमेव सिद्ध्यति नित्यकृतिजन्यत्वम् एककृतिजन्यत्वम् एवं व्याख्यानं कुर्वन्ति तथा नास्ति क्षित्यङ्करादिषु कार्यत्वहेतुना सिद्ध्यत् ज्ञानादिकं नित्यं सर्वविषयकं भवति इत्येव मया गृहीतः अर्थः एवं रीत्या आभ्याम् अनुमानाभ्यां तत्र समवायः साध्यते तत्र अप्रयोजकताशङ्कां कृत्वा अत्र अनुकूलतर्कः उच्यते अन्ते हेतुरस्तु नाम विशिष्टबुद्धित्वम् उभयत्राप्यस्तु विशेषणसम्बन्धमेकत्वं वा विशेषणसम्बन्धनिमित्तकत्वं वा मास्तु इति उच्यते तत्र अनुकूलतर्कः अस्ति इत्युच्यते यदि विशिष्टसाक्षात्कारः सम्बन्ध अविषयकः अथवा सम्बन्ध अनिमित्तकः इत्युच्येत तर्हि समूहालम्बनात्मकज्ञानेऽपि विशिष्टबुद्धित्वं स्यात् घटपटौ इत्यादिषु अतः यत्र विशिष्टसाक्षात्कारत्वं तत्र सम्बन्धविषयकत्वम् अस्ति यत्र विशिष्टसाक्षात्कारत्वं तत्र सम्बन्धजन्यत्वम् अस्ति यदि सम्बन्धजन्यत्वं न स्यात् तर्हि विशिष्टसाक्षात्कारत्वमपि न स्यात् इत्येवं रीत्या अनुकूलतर्कः अस्ति इति सम्यक् उपवाचितं तत्त्वचिन्तामणेः अर्थं बुद्ध्वा सम्यक् अवगत्य सम्यक् निरूपितम् अनन्तरं वैद्यसुब्रह्मण्यवासवर्तन्ते अग्रे वैद्यी सुब्रह्मण्यन् महाभागाः वैद्यसुब्रह्मण्यः यत्र अनेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः इति विषयमधिकृत्य खण्डयतु अन्म्यूट् कुर्वन्तु कृपया अहमपि अन्म्यूट् करोमि करोमि वैयाकरणः सन्ति वा इदानीं गतवन्तो बिल्वेश्वर्याः सन्ति बिल्वेश्वर्याः महाभागाः न सन्ति बिल्वेश्वर्याः सन्ति जा महाभागा न सन्ति वा एवं पङ्कजव्यासवर्याः अपि पङ्कजव्यासवर्याः एतेपि सन्ति सन्ति एवं नमस्ते सभापतिभ्यश्च अस्याः सभायाः अध्यक्षवर्यान् कर्णाटकसंस्कृतविश्वविद्यालयस्य कुलपतिमहोदयान् अस्मत् प्राचार्यान् देवनाथन् महाभागान् प्रणम्य अहमत्र परिभाषेन्दुषे यत्र अनेकविधमान्तर्यं तत्र स्थानत आन्तर्यं बलीयः इति परिभाषामधिकृत्य उपपादयितुमत्र प्रयासं करोमि
सम्या च परिभाषा च विधिर्नियम एव च अतिदेशोधिकारश्च सूत्रं षड्विधं स्मृतम् इत्यभ्युक्तोक्त प्रकारेण षट् प्रकारकाणि सूत्राणि सन्ति इति सर्वे वयं जानीमः। तत्रापि विधिसूत्रमेव सर्वप्रधानं भवति सर्वेभ्यः अपि सूत्रेभ्यः सर्वेष्वपि सूत्रेषु तदेव प्रधानं भवति। विधिसूत्राण्येव उपकुर्वन्ति संज्ञासूत्राणि परिभाषासूत्राणि अधिकारसूत्राणि एवं। तस्मिन् विधिसूत्रे त्रयः अंशाः भवन्ति उद्देश्यं विधेयं निमित्तं। तत्र उद्देश्यं षष्ठ्यां विभक्तौ विधेयं प्रथमायाम् उद्देश्यं षष्ठ्याम् अथवा पञ्चम्यां विधेयं प्रथमायां निमित्तं सप्तम्याम् अथवा पञ्चम्यां विभक्तौ भवति इति विभक्त्या तेषां परिज्ञानं कर्तव्यं वर्तते। तत्रापि विधेयं त्रिविधं वर्तते आदेशः आगमः प्रत्ययः। उद्देश्यविधेययोः सापेक्षत्वात् यतः विधेयं त्रिविधं ततः उद्देश्यमपि त्रिविधम् इति वक्तव्यम्। तत्र विधेयं त्रिविधम् इत्युक्तम् आदेशः आगमः प्रत्ययः इति। एवमेव उद्देश्यमपि त्रिविधं स्थानी आगमी प्रकृतिश्च। अत्र क्रमशः योजनीयं वर्तते स्थानिनः स्थाने आदेशो भवति आगमिनमुद्दिश्य आगमो विधीयते प्रकृतिमुद्दिश्य प्रत्ययो विधीयते इत्येवं रीत्या अर्थे कल्पिते सूत्रार्थः स्पष्टी भविष्यति सर्वेषु विधिसूत्रेषु। तत्रापि यदा वयम् आदेशं स्वीकुर्मः तत्रापि एतेषु त्रिषु विधेयेषु आदेशसम्बन्धिनी इयं परिभाषा वर्तते यत्र अनेकविधमान्तर्यं तत्र स्थानतान्तर्यं बलीयः इति इयं परिभाषा आदेशसम्बन्धिनी परिभाषा। अतः एव एतत् सर्वं मया किञ्चित् पूर्वम् उक्तम्। आन्तर्यम् इत्यस्य कोऽर्थः सादृश्यम् इत्यर्थः। अस्या परिभाषायाः प्राक्तनी परिभाषा वर्तते निर्दिश्यमानस्य आदेशाः भवन्ति इति। सा परिभाषा स्थानिप्रयुक्त अतिव्याप्तिवारणाय आरब्धा तत्सन्दर्भे आदेशप्रयुक्त अतिप्रसक्तिवारणाय परिभाषेयम् आरब्धा इति पूर्वपरिभाषायाः अस्याश्च साङ्गत्यम् उच्यते। इदानीम् आदेशः विधेयेषु अन्यतमः स च आदेशः तत्र चतुर्धा विभक्तुं शक्यः एकाल् अनेकाल् षित् ङित् यः तावत् पञ्चविधः इति वक्तुं शक्यते यः तावत् एतेषु न षित् न ङित् न एकाल् न अनेकाल् अनेकाल् एतेषु चतुर्षु आयात्येव। इदानीं चेता स्तोता इत्यादिषु स्थलेषु आदेशप्रयुक्त अतिव्याप्तिः वर्तते। कथम् आदौ चेता स्तोता इत्यस्य रूपसिद्धिं पश्यामः। चीञ्च अयने इति धातुः अस्माद् धातोः कृत्प्रत्ययः तृच् प्रत्ययो भवति। चकारस्य इत्संज्ञायां निवृत्तौ चि तृ इति स्थिते अयं तृप्रत्ययः आर्धधातुकः तिङ्क्षित् सार्वधातुकम् इति सूत्रं। तिङ्प्रत्ययः षित्प्रत्ययश्च सार्वधातुकसंयुक्तो भवति। यः तावत् षिङ् तिङ्क्षित् न भवति धातोर्विहितः प्रत्ययः सः आर्धधातुको भवति आर्धधातुकं शेषः इत्यनेन सूत्रेण। अतः तृ इति प्रत्ययस्य आर्धधातुकसंज्ञा वर्तते। यदा कश्चन सार्वधातुकप्रत्ययो वा आर्धधातुकप्रत्ययो वा परत्र भवति तदानीं धातोः गुणः भवति सार्वधातुक आर्धातुकयोः इति सूत्रेण। इगन्तस्य अङ्गस्य धातोः गुणः भवति सार्वधातुके प्रत्यये परे वा आर्धधातुके प्रत्यये परे वा। अतः अयम् आर्धातुकप्रत्ययः परत्र वर्तते अतः ची धातुः इगन्तं च वर्तते अतः तस्य गुणः कर्तव्यः। तत्र इकारस्य स्थाने इगन्तस्य अङ्गस्य अन्त्यस्य इकारस्य गुणो भवति। गुणो नाम कः अदेङ्गुणः इति सूत्रेण अकारस्य एकारस्य ओकारस्य च गुणसंज्ञा विधीयते।
अतः एतेषु त्रिषु गुणसम्यकेषु अकार इकार औकारेषु त्रिषु कः इकारस्य स्थाने कर्तव्यः इति चेत् तर्हि सदृशः आदेशः कर्तव्यः स्थानिनः स्थाने सदृशः आदेशः कर्तव्यः इत्युच्यते तर्हि इकारेण सादृश्यं गुणसम्यकेषु एतेषु त्रिषु द्वयोः वर्तते इकारेण सादृश्यम् अकारेपि वर्तते एकारेपि वर्तते अकारेण कथं सादृश्यमस्ति मात्रासाम्यं वर्तते इकारः एकमात्रिकः अकारोपि एकमात्रिकः अतः मात्रासाम्यमस्ति इति कारणात् इकारस्य स्थाने अकारादेशोपि प्रवर्तते इकारस्य स्थानं तालु एकारस्य कण्ठतालुस्थानं वर्तते एदैतो कण्ठतालु इत्युक्तत्वात् अतः इकारस्य स्थाने एकारादेशोपि प्रवर्तते स्थानसाम्यमादाय अतः इकारस्य स्थाने मात्रासाम्यमादाय अकारादेशकर्तव्यो वा उत स्थानसाम्यमादाय एकारादेशकर्तव्यो वा इति संशयः वस्तुतः अत्र इकारस्य गुणे कृते चेत्र इति रूपं कृदन्तस्य प्रातिपदिकसंज्ञा ततः सुबुत्पत्तौ चेता इति रूपं जायते परन्तु अत्र इकारस्य स्थाने अकारो वा एकारो वा इति संशयः अस्ति कः कर्तव्यः इति प्रश्ने एतादृश यदि अकार क्रियेत तर्हि अनिष्टं स्यात् अतिप्रसक्तिर्वर्तते एतद् अतिप्रसक्तिदोषवारणाय परिभाषेयम् आरब्धा यत्रानेकविधमान्तर्यं तत्र स्थानत आन्तर्यं बलीयः यत्र इदानीं यदा एकस्य स्थानिन स्थाने अनेके आदेशाः प्रवर्तन्ते तत्र सदृशः आदेशः कर्तव्यः इति एकः अर्थः स्थानेन्तरतमः इति सूत्रस्य पुनः द्वितीयोऽप्यर्थः वर्तते यत्र एकस्य स्थानिनः स्थाने अनेकविधमान्तर्यं स्वीकृत्य पुनः अनेके आदेशाः प्रवर्तन्ते तदानीं स्थानसाम्यं येन आदेशेन सह वर्तते स एव आदेशः कर्तव्यः इति अयं द्वितीयः अर्थः कथं लभ्यते इति अग्रे उच्यते इदानीं स्थानेन्तरतमः इति सूत्रबलादेव इयं परिभाषा सिध्यति इति अर्थात् स्थानेन्तरतमः इत्यनेनैव अयम् अर्थः लब्धः तदेव अनेन अनूद्यते इति तात्पर्यं तर्हि यत्र एकस्य स्थानिनः स्थाने अनेकविधिन्नकृतमान्तर्यं यत्र स्थानकृतं तद्भिन्नकृतम् अनेकविधम् आन्तर्यं निमित्तीकृत्य यदा एकस्य स्थानिनः स्थाने एव पुनः अनेके आदेशाः प्रवर्तन्ते तदानीं स्थानसाम्यं स्वीकृत्यैव अर्थात् यः आदेशः स्थानतः सदृशो भवति स एव आदेशः तत्र तस्य स्थानिनस्थाने कर्तव्यः इति आयाति तर्हि प्रथमवाक्यस्य वाक्यार्थस्य कुत्र समन्वयः इति चेत् इको एनचि इत्यादौ वक्तव्यम् इकस्थाने यनादेशो विधीयते इकारस्य स्थाने ज्यावाराल एतेषु चतुर्षु कर्तव्येषु कः कर्तव्यः इति चेत् सदृशः आदेशः कर्तव्यः इकारः तालव्यः यकारोऽपि तालव्यः त इकारस्य स्थाने यकारादेशः क्रियते इति तत्र अनया परिभाषया इकारस्य स्थाने यकारादेशः इति न स्थानेन्तरतमः इति इति सूत्रबलादेव इकारस्य स्थाने यकारादेशो लभ्यते इति वक्तव्यम् तर्हि अस्या परिभाषाया प्रयोजनं चावत् चेता स्तोता इति वक्तव्यम् इति भेदः तर्हि इदानीं द्वितीयः अर्थः कः अस्य सूत्रस्यैव यदा एकस्य स्थानिनः स्थाने अनेकविधम् आन्तर्यं स्वीकृत्य यदा पुनः अनेकेषाम् आदेशानां प्रसक्तिरस्ति तदानीं स्थानतः यः सदृशः आदेशः स एव कर्तव्यः इति तर्हि इदानीं चेता इत्यत्र चीतृ इत्यवस्थायाम् इकारस्य स्थाने द्वौ आदेशौ प्रसक्तौ अकारः एकारश्च अकारः मात्रासाम्यं स्वीकृत्य प्रवर्तते एकारः स्थानसाम्यं स्वीकृत्य प्रवर्तते स्थानकृतान्तर्येण एकः आदेशः तद्भिन्न मात्रासाम्यकृत आदेशेन अपरः कश्चन आदेशः इत्येवम् उभयोः आदेशयोः अत्र प्रसक्तिरस्ति अस्याम् अवस्थायाम् अनया परिभाषया अभीष्टार्थलाभः स्थानसाम्यं येन आदेशेन सह वर्तते स एव आदेशः स्थानिनः स्थाने कर्तव्यः इति अतः इकारस्य स्थाने स्थानसाम्येन
आदेशः स्थानसाम्यं केन आदेशेन सह वर्तते एकारेण सह वर्तते अतः एकारः आदेशः इकारस्य स्थाने भवति चेत्र इति जाते पुनः प्रातिपदिक प्रातिपदिककार्येषु कृतेषु चेता इति अभीष्टं रूपं सिद्ध्यति इति इयं परिभाषा कथं सिद्ध्यति अस्या परिभाषाया सत्वे किं मानम् इत्येतद् अत्र उच्यते स्थानेऽन्तरतमः इत्यतः प्राक् षष्ठी स्थाने योगा इति सूत्रं वर्तते षष्ठी स्थाने योगा इत्यस्मात् सूत्रात् तत्र एकदेशानुवृत्तिः कर्तुं शक्या आसीत् स्थाने इति पदस्य एकदेशानुवृत्तिः कर्तुं शक्या एवं तस्याः तस्य पदस्य अनुवृत्तौ अत्र अनुवृत्तेः अत्र सम्भावनायां सत्यामपि पुनः सूत्रे स्थाने ग्रहणं कृतं स्थानेऽन्तरतमः इति एकदेशानुवृत्त्या नाम तत्र स्थाने स्थाने योगा इति समस्तं पदं खलु अतः तस्मात् स्थाने इति पदस्य एकदेशस्य अनुवृत्तिः इति नाम तत्र किमपि स्वरितत्वं वा किमपि वर्तते स्थाने स्वरितेनाधिकारात् तत्र स्वरितस्वरबलात् स्थाने इति पदस्य अनुवृत्तेः अत्र सम्भावना वर्तते तथापि अत्र स्थाने पदं पुनः उपात्तं वर्तते सूत्रे अतः उपात्तस्य किञ्चित् अधिकं प्रयोजनं वक्तव्यम् पुनः तथा अतः स्थाने ग्रहणं तु अनुवर्तते च ततः अनुवृत्तिर् कर्तुं शक्या अत्रापि स्थाने ग्रहणं वर्तते शक्या इति न अनुवर्तते च इदानीं षष्ठी स्थाने योग इत्यतः सूत्रे षष्ठी स्थाने योग इत्यत्र स्थाने शब्दः प्रसङ्गपरः अत्र तु स्थाने शब्दः ताल्वादिस्थानपरश्चेत् भवदुक्तरीत्या सत्यं तदेव षष्ठी स्थाने योग इत्यत्र स्थानशब्दः प्रसङ्गपरः अधुना इदानीं द्वितीयवाक्यार्थे तावत् इदानीं तद्द्वितीयवाक्यं यदा गच्छामि तदानीं तत्र उद्घाटितो भवति सः विषयः षष्ठीस्थाने योग इत्यतः स्थाने पदम् अनुवर्तते अत्र वाक्यद्वयं वर्तते स्थानेऽन्तरतमः इत्यत्र षष्ठीस्थाने योग इत्यतः स्थाने इति पदम् अनुवृत्तं स्थाने स्थानेऽन्तरतमः इत्येवं रीत्या अत्र त्रीणि पदानि सन्ति स्थाने अनुवृत्तस्य स्थाने इति पदस्य प्रसङ्गे इत्यर्थः प्रसङ्गे सति स्थाने कस्य स्थाने स्थानिनः स्थाने सदृशः आदेशो भवति अन्तरतमः आदेशो भवति सदृशः आदेशो भवति इति प्रथमः प्रथमं वाक्यं द्वितीये वाक्ये अस्मिन् सूत्रे यत् स्थानेऽन्तरतमः इत्यस्मिन् सूत्रे यत् स्थाने इति पदं तद् तृतीयान्ततया परिणमते स्थानेन अन्तरतमः पुनः अस्मिन् द्वितीयवाक्येऽपि स्थाने इति षष्ठीस्थाने योग इत्यतः यत् स्थाने इति पदम् अनुवृत्तं तद् द्वितीयवाक्ये परिणमति स्थाने परिणमते इत्युक्तौ कर्मकर्तरि प्रयोगः अस्तु महोदय स्थाने स्थानेन अन्तरतमः इति द्वितीयं वाक्यम् अस्य को अर्थः इदानीम् अत्र यत् स्थानपदं वर्तते ताल्वादिस्थानपरं तर्हि प्रसङ्गे सति ताल्वादिस्थानेन यः अन्तरतमः ताल्वादिस्थानेन यद् अन्तरतमः सदृशतमः सः आदेशः स्थानिनः स्थाने कर्तव्यः इति द्वितीयवाक्यार्थः लब्धः तर्हि अस्यैव अनुवाद भूतोऽयम् अनुवा यत्र अनेकविधमान्तर्यं तत्र स्थानतान्तर्यं बलीयः इति इयं परिभाषा इत्येवं रीत्या परिभाषायाः सिद्धिः अत्र निरूपिता अत्र तमग्रहणात् सादृश्यम् अनेकविधं वर्तते इति ज्ञायते अत्र कानि तानि स्थानगुणप्रमाण अर्थकृतसाम्यानि अत्र ग्रन्थे तावत् वाग्धनिः इत्यादौ तु केन वाक्येन कर्तव्यं प्रभाषायाः सञ्चारः कर्तव्यो वा न वा वाग्धनिः तत्र तावत् प्रथमवाक्यस्य सञ्चारो भवति यथा यत्र बाह्यप्रयत्नसाम्यं स्वीकृत्य व्यवस्था क्रियते आम् सादृशसामान्यं स्वीकृतम् एवं तर्हि प्रथमवाक्येन अयमर्थः बुद्धः सामान्यतः यत् सदृशः सः आदेशो भवति पुनः वाग्हरिः इत्यत्र पश्यतु वाग्हरिः इत्यवस्थायां पूर्वसवर्णः कर्तव्यः पूर्वसवर्णाः के कवर्गीयाः पञ्च
एवं खलु तेषु कः कर्तव्यः सदृशः कः बाह्य प्रयत्न साम्यं स्वीकृत्य क्रियते अदेव तत्र परिभाषया व्यवस्थापनं कर्तव्यं स्थानकृतान्तर्यं किमपि नास्ति तत्र परिभाषया कुत्र व्यवस्था यत्र स्थानकृतान्तर्यं पुरस्कृत्य एकः आदेशः तद्भिन्नकृतं साम्यं पुरस्कृत्य एकः अनेके आदेशाश्च यदा प्रवर्तन्ते तदानीं परिभाषया व्यवस्था तत्र तु तथा नास्ति अतः प्रथमवाक्येनैव सः अर्थः सिद्धः अत एव तत्र अवतारिकायामपि अकारोऽपि स्याद् इति अपि न स्थानतः तत्र एकारः समुच्चयते किल प्रमाणतः अन्तर्यात् अकारोऽपि स्याद् इति अपि न तस्यैव खलु ग्रहणं क्रियते तदानीमेव परिभाषाया प्रवृत्तिः वक्तुं शक्य एवम् एकारोऽपि इति अकारोऽपि इति अपि शब्देन एकारस्य समुच्चयः क्रियते एवम् अतः यत्र स्थानकृतं तद्भिन्नकृतं च तत्रैव परिभाषायाः प्रवृत्तिः अङ्गीकार्य एवं चत्वारि आन्तर्याणि सन्ति सादृश्यानि अत्र स्थान स्थानगुणप्रमाण अर्थकृतसाम्यानि स्थानसाम्यस्य उदाहरणं तावत् चेता स्तोता इदानीं सूत्रे विद्यमानस्थानेऽन्तरतमः इत्यत्र स्थाने शब्दः स्थाल्वादिस्थानपरः इत्युक्तं परन्तु पूर्ववाक्ये सामान्यपरवाक्ये स्थाने शब्दः पुनः प्रसङ्गपर एव वक्तव्यः एवमेवं षष्ठीस्थाने विचित्रं पश्यन्तु पूर्वस्मिन् अस्मिन्नपि सूत्रे वस्तुतः एतत् परिभाषायाः अभावे स्थानशब्दः प्रसङ्गपर एव वाक्यः सामान्यपरवाक्ये कुतः प्रसङ्गे सति अनेक अनेकानाम् आदेशानां प्रसङ्गे एकः कर्तव्यः खलु सदृशः कर्तव्यः इति आवृत्ते पुनः पूर्वस्मिन् सूत्रे स्थानशब्दोऽपि प्रसङ्गपरः पुनः स्थानशब्दस्य द्वितीयशब्दे एव द्वितीयवाक्ये एव अन्यार्थकत्वं वक्तव्यं न द्वितीय सत्यमेवं तदेव खलु मयापि तदेव खलु उक्तम् अन्यथा उक्तं वा तथैव प्रथमवाक्ये तु प्रकृतसूत्रेपि स्थानशब्दः तत्पर एव प्रसङ्गपर एव आमां परन्तु सामान्यतया यदा कौमुद्यव्यवस्थायां स्थानेन्तरतमः इत्युक्तौ प्रसङ्गपरः इति स्थानेन्तरतमः तत्र तावत् परिभाषासिद्धिः कथम् इति नोच्यते खलु तत्र अस्य अनुवृत्तिरपि अस्ति इति नोच्यते स्थाने ग्रहणस्य अनुवृत्तिरस्ति इत्यपि नोच्यते स्थानेन्तरतमः इति सूत्रं केवलं चेत् स्थानशब्दः प्रसङ्गपरः इति नालोच्यते इदानीम् अस्य तु अत्रापि सूत्रे स्थानशब्दः प्रसङ्गपरः इति आलोच्यते इति वदामि स्थानसाम्यस्य उदाहरणं तावत् इकोयन चेत्यादौ इकारस्य स्थाने यकारादेशो भवति स्थानसाम्यमादाय पुनः प्रमाणकृतसाम्यं तावत् प्रमाणं नाम अत्र मात्रा मात्रासाम्यस्य उदाहरणं तावत् अमू इति अधशब्दस्य पुल्लिङ्गे सर्वनामसम्यकोऽयम् अधशब्दः तत्र पुल्लिङ्गे प्रथमाविभक्तौ द्विवचने अमू असौ अमू अमी अमू इति रूपं तत्र अधशब्दात् औ प्रत्यये कृते त्यदाद्यत्वे पररूपे अध औ इति जाते वृद्धिरेचि इति सूत्रेण वृद्धौ कृतायाम् अदौ इति जाते अधसोऽसेर्दादुदोमः इति सूत्रेण दकारस्य स्थाने मकारादेशः तत्परस्य वर्णस्य उकारादेशश्च विधीयते तर्हि उकारः अष्टादश अपि अत्र प्रवर्तेन तर्हि अष्टादशसु प्रसक्तेषु औकारः द्विमात्रिकः अतः द्विमात्रिकस्य औकारस्य स्थाने द्विमात्रिकः ऊकारः दीर्घः आदेशो भवति अमू इत्यभीष्टं सिद्ध्यति इदत् एतत् तावत् मात्रासाम्यस्य उदाहरणं ततः परं स्थानप्रमाणगुणगुणशब्देन अत्र बाह्यप्रयत्नः स्वीक्रियते वाग्हरिः इत्यत्र वाग्हरिः झयोः अन्यतरस्यां झयः परस्य अकारस्य पूर्वसवर्णः विकल्पेन विधीयते घकार हकारस्य पूर्ववर्णः घकारः तत्सवर्णाः कवर्गीयाः पञ्चपि वर्णाः तेषु पञ्चसु अपि प्राप्तेषु कः कर्तव्यः इति चेत् हकारस्य बाह्यप्रयत्नं बाह्यप्रयत्नः अस्ति संवारः संवारनादघोष महाप्राणः अतः तादृशबाह्यप्रयत्नवान् घकार एव हकारस्य स्थाने आदेशत्वेन क्रियते वाग्घरिः इत्यभीष्टं सिद्ध्यति ततः परम् अर्थकृतसाम्यं स्वीकृत्य तृज्वत्क्रोष्टुः इति सूत्रं वर्तते क्रोष्टुः क्रोष्टुशब्दः उकारान्तः सः त्रिजन्तवद्रूपं लभते इत्युक्तं सर्वनामस्थाने परे
तरी त्रिजन्तरूपाणि अनेकानि सन्ति भोक्तृ गन्तृ क्रोष्टृ इति तरी अर्थसाम्यं क्रोष्टृ शब्देनैव वर्तते इति क्रोष्टृ इति त्रिजन्तः एव क्रोष्टि इति उकारान्तस्य शब्दस्य स्थाने अतिदिश्यते इत्येवम् उच्यते एवं अत्र चत्वारि साम्यानि प्रदर्शितानि ग्रन्थे परन्तु तत्र चतुर्विधम् इत्युक्तं किल तत्र स्थान अर्थ गुण प्रमाणकृत इति तत्र प्रमाणस्यापि गुणत्वादेव यदि तथा पश्यामश्चेत् पृथग्ग्रहणं किमर्थम् इति प्रमाणस्य गुणत्वेन ग्रहणं नास्ति खलु किं प्रमाणं तत्र तत्र कुत्रचित् पठितं मया कुत्र स्मर्यते तावद् किम् आचार्यः बिल्वेशमहोदय तथा शङ्का तत्र उदेति वा न वा उदेति परन्तु प्रमाणशब्देन उदात्तादेव गृहीतः नाम अत्र किञ्चित् भिन्नं नाम तत्र न्यायरीत्या प्रमाणशब्दस्य यथा मया मन्ये गुणाः भेदकाः इत्यत्र प्राचीनानां पक्षे गुणशब्देन उदात्ताः ग्रहणग्राह्याः इति पक्षः अपि अस्ति खलु एवमेवम् अनन्तरं नागेशादिपक्षे गुणाः भेदकाः इत्यत्र गुणशब्देन उदात्तयः अपि ग्राह्याः इति नागेशादिभिः व्यवस्थापितम् एवमेवं नोरमाकारेण मध्ये गुणशब्देन उदात्ताः न उदात्तादयः न ग्राह्याः अतः केषाञ्चित् पक्षे गुणशब्देन ते न ग्राह्याः इति स्यात् अतः तेषामपि सङ्ग्रहार्थं तथा उक्तं स्यात् इति मन्ये नाम कुत्रचित् तु परन्तु भवतां प्रश्नानुसारं तथा तत्र ब्राह्मणवशिष्ठन्यायेन इति उपपादितम् इति कुत्रचित् स्मर्यते तस्मात् तत्र कुत्र ग्रन्थे इति न स्मर्यते तत्तु सिद्धान्तरीत्या स्यात् नागेशसिद्धान्तरीत्या एवमेवं उदात्तयः अपि कुतः प्राचीनानाम् अपि परिभाषा वक्तव्या खलु केवलं नागेशरीत्यैव योजना इति तु एवं इति मम भाति ब्राह्मणवशिष्ठन्यायः इति समीचीनः अस्ति ग्रहीतुं शक्यते एवं तदेव प्राचीनानां मते अपि तत्र पूर्वं परिभाषा आसीदेव किल अस्तु एतद् अतिरिच्यापि कानिचन साम्यानि सन्ति आनुपूर्वी साम्यमपि स्वीक्रियते यथा पद्दन्नोमासृन्निशसन् यूषन् दोषन् यकैञ्चकन् नुदन् आसैञ्चस्प्रभृतिषु इत्यत्र पादशब्दस्य पदादेशो उच्यते किमर्थं चरणशब्दस्य वा अङ्घ्रिशब्दस्य वा पदादेशो न तत्र अर्थसाम्यं न स्वीक्रियते अपि तु आनुपूर्वी साम्यं स्वीक्रियते अत एव पादशब्दस्य पदादेशः नासिकाशब्दस्य नस्सादेशः इत्येवं रीत्या दन्तशब्दस्य दत्तादेशः इत्येवं रीत्या आनुपूर्वी साम्यं स्वीकृत्य तत्र आदेशानां स्थानेन स्थाने विनियोगः इत्येवमपि वर्तते पुनः अन्यदेकं साम्यं वर्तते अन्यनिरूपितसाम्याभाव एव साम्यम् इति इदानीम् उदाहरणार्थं कुत्र नष्टाश्वदग्धरथन्यायेन नष्टाश्वदग्धरथन्यायः इत्युच्यते इदानीं यज्ञ देवदत्त यज्ञदत्तौ वर्तेते उभयोर्निकटे अश्वः रथश्च वर्तते एकस्य रथः नष्टः एकस्य रथः दग्धः एकस्य अश्वः मृतः तर्हि इदानीं परस्परं तत्र उपकुरुतः एते अग्रे कार्यं परस्परं विनियोगं कृत्वा कार्यं वहन्ति तद्वदेव अत्रापि शास्त्रे इति इदानीम् उदाहरणार्थं ऋकारस्य स्थाने गुणः विधीयते उदा यत्र वर्तते इत्यादिषु भृतुपदः धातुः सः तत्र पुगन्तलघुपदस्य च इति सूत्रेण सार्वधातुकार्धातुकप्रयोग गुणः विधीयते ऋकारस्य स्थाने ऋकारस्य स्थाने गुणसम्यकेषु त्रिषु अकार अकारैकार औकारेषु त्रिषु कः कर्तव्यः इति चेत् इदानीम् अकारस्य स्वसदृशः आदेशो नास्ति ऋकारस्य स्वसदृशः आदेशो नास्ति अकारस्य स्वसदृशः स्थानी नास्ति अन्यनिरूपित साम्यं नास्ति इति इदानीम् एकारः वर्तते एकारः यः गुणसम्यकः सः इकारस्य स्थाने भवितुमर्हति तयोः स्थानसाम्यमस्ति इति कारणात् एवं च इकारस्य सदृशः आदेशोऽपि वर्तते एकारस्य सदृशः स्थानी अपि वर्तते एवम् उकारस्य स्थाने ओकारादेशो भवति गुणसम्यकः स्थानसाम्यमादाय द उकारस्य सदृशः आदेशः ओकारः ओकारस्य सदृशः स्थानी उकारः तर्हि एवं रीत्या इकारस्य एकारस्य परस्परसाम्यं वर्तते उकारस्य ओकारस्य च परस्परसाम्यं वर्तते
साम अन्य निरूपित साम्यम विना ऋकारोपि वर्तते अर्थात आदेश निरूप ऋकार ऋकार निरूपित साम्यवद आदेश कश्चन नास्ति एवं अकार निरूपित साम्यवद स्थानी नास्ति अतः अनयोः परस्पर अन्य निरूपित साम्यम उभयोरपि नास्ति इति कारणात् इदमेव अनयोः साम्यम ऋकार अकारयोः साम्यम इति कृत्वा ऋकारस्य स्थाने अकारादेश प्रवर्तते स च उरन्रपरः इति शास्त्रेण रफरस्सन् प्रवर्तते रेफशिरस्स शिरस्कस्सन् प्रवर्तते इति ऋकारस्य स्थाने अकारादेश कृतते क्रियते वर्तते इत्यादीनि रूपाणि जायन्ते इत्येवं रीत्या ग्रन्थे एतानि चत्वारि सादृश्यानि प्रतिपादितानि इतोपि एवं रीत्या साम्यं निरूपयितुं अत्र व्याख्या व्याख्याने वर्तते एतादृश साम्यं सम्यक् सम्यक् भो अलं वैद्यसुब्रह्मण्यः वैद्यि महाभागः तत्र आचार्याणां विषये अत्यन्तं श्रद्धाम् आवहति अयं तेपि तथा वत्सलाः सर्वेषां विषये तथा अस्य विषयेपि अत्यन्तं वात्सल्यं तेषाम् आसीत् इतः परं समापयन्तु भो सर्वेषां कृते धन्यवादम् उक्त्वा समापयन्तु वदन्तु वदन्तु सर्वेभ्यो नमः इयं सभा यस्यां स्मृतौ चलति तैः सह इदानीं ये वाक्यार्थं कृतवन्तः तेषां विषये मम तेषां विषये वक्तुं मम एतावत्पर्यन्तम् अवकाशो न लब्धः इति कृत्वा इदानीम् अहम् अवकाशं स्वीकृत्य वदन्नस्मि तैः महानुभावैः यत्र अध्ययनं कृतं तदनन्तरं तदनन्तरकाले तत्रैव मयापि गत्वा अध्ययनम् आरब्धं येषां गुरुणे येषां गुरुणां निकटे तैः अध्ययनं कृतं प्रतिदिनं तेषां मुखतः रमण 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 इत्येव ते प्रतिदिनं स्मरन्ति स्म यथा तथा स्मरन्ति स्म अस्माकं गुरुचरणाः यथा इतरेषां छात्राणाम् असूयापि भवति स्म सर्वेषां विषये रमणः एवं करोति रमणः एवं करोति स्म रमणः तथा वाक्यार्थं कृतवान् तद्रमणः एवम् अस्माकं बहु कोपोऽपि भवति स्म तथा तेषाम् उपरि तेषाम् आदरः अस्मा मया तु सान्निध्यवशात् गुरुचरणः किमर्थं तेषामेव किमर्थं बहुवारं नाम स्वीकुर्वन्ति भवतां के छात्रास्सन्ति इतरेषां छात्राणां नाम बहु भवता भवद्भिः तथा बहु न स्वीक्रियते केवलं तस्यैव एकस्य नाम वारं वारं स्वीक्रियते वाक्यार्थश्चेत् रमणवदेव पठनीयं चेत् तद्वदेव पठनीयम् एवं सर्वेषां विषये तेषामेव उदाहरणं कुर्वन्ति स्म गुरुचरणाः किमर्थम् इत्युक्तौ तैः अत्यन्तं रमणीयं समाधानम् इदं श्रुत्वा श्रुत्वा तेऽपि प्रतिवारं हसन्ति स्म एकपर्यायं तु तैः समाधानं कृतम् अहं किमर्थं रमणं वाञ्छामि इत्युक्तौ कारणद्वयं तैः नास्ति तादृशः एकः आगत्य मया त्वं भवान् बुद्धिमान् असि किञ्चित् गृहम् आगत्य पठसि चेत् तव उन्नतिर्भवति इति एकं वाक्यं श्रुत्वा तथा श्रद्धया पठितवान् इति एकं तदीय तं पाठयितुं मया तावत् नैट् औट् कृतमस्ति तस्य प्रश्नान् श्रुत्वा इदानीं भवन्तः सर्वे मन्निकटे आगत्य मन्निकटे आगत्य पठनार्थम् उत्साहं प्रदर्शयन्ति इत्यत्र कारणं तस्य पाठनमेव कुतः तत्पाठनार्थं मया तथा सज्जीकृतः ग्रन्थः इति कृत्वा तथा व्यग्रतः तथा पृच्छति स्म तस्य प्रश्नस्य समाधानार्थं मया रात्रौ दिनं वारं वारं पाठात् पूर्वं द्विवारं त्रिवारं तं ग्रन्थम् आलोक्य तस्मै उपदिशामि स्म इति तैरुक्तम् अतः भवन्तः यमुद्दिश्य इदानीं अहं कोम्पलसत्यनारायणशास्त्रिनिकटे गच्छामि इति भवन्तः पलायित्वा आगच्छन्ति खलु कारणं स एव महानुभावः अस्ति इति कृत्वा भवतामपि पूज्यः इति एकवारं तैः समाधानं कृतम् इति कृत्वा तथा तेषां तथा बुद्ध्यासीत् तथा श्रद्धया पठितवन्तः तादृश इदानीं पश्यन्तु इदानीं पुनः सर्वेषां मेलनं भवति करोनावशात् अस्माकं विरामो जातः इदानीं मेलनावकाशे ते न सन्ति
इति तु दौर्भाग्यस्य विषयः परन्तु इदानीम् इदं तत्तु मनः क्षोभान्यूनं जातमस्ति कुतः एतादृश स्मृतिवशेन ते अस्माकं स्मृतिपथौ सर्वदा वसन्ति इति तु भगवन्तं वेङ्कटेश्वरम् एवं विश्वनाथं च प्रार्थयन्तः तेषां कीर्तिस्तु एवं शिष्यपरम्परारूपेण एवं यद्यपि विद्या द्विविधा इति कौमुद्यामुक्तं तदा ते न सन्ति इति न चिन्तनीयं तेषां छात्ररूपेण तेषां विद्यापरम्परारूपेण अस्मासु ते वर्तन्ते एव इति अहं वारं वारं स्मृत्वा अवकाशं दत्तवद्भ्यः नमस्कारं स्मरामि। तत्र एकं वैशिष्ट्यमस्ति लघुभूतं वैशिष्ट्यं तत् इदानीं श्रद्धाविषये तेषां कथयामि। आरम्भे यदा ते सैन्स् क्षेत्रे आसन् वस्तुतः विज्ञानक्षेत्रे पठन्तः आसन् ततः त्यक्त्वा यदा संस्कृतक्षेत्रे आगताः कुम्भलसत्यनारायणशास्त्रीचरणानां सविधे तदानीं तावत् तेषां क्लेशः आसीत् संस्कृतं न जानन्ति स्म सम्यक् कथं लेखनीयम् इत्यादिकम्। अतः तैः किं कृतं सर्वादीनि सर्वनामानि इति एतावत् सूत्रपर्यन्तं बालमनोरमैव कण्ठस्थीकृतं परीक्षायां लेखितुं। तदानीम् आचार्यैः उक्तम् अस्माकं प्रगुरुभिः नाम कुम्भलसत्यनारायणशास्त्री विभो एवं पठति चेत् कियत्पर्यन्तं भवान् कण्ठस्थीकरिष्यति श्रद्धा वर्तते तत्सत्यम् अतः किञ्चित् वाक्यनिर्माणम् इत्यादिकं तत् पृथक्तया तेषां कृते पाठितं तावती श्रद्धा आसीत् बालमनोरमैव सर्वादीनि सर्वनामानि इति सूत्रपर्यन्तं कण्ठस्थीकृतं परीक्षायां कदाचित् अन्यथा न लिखेयम् इति तावती श्रद्धा ग्रन्थे तेषाम् आसीत् इति वैशिष्ट्यं तथा एवमासीत्। आरभ्यते तत्र अवधिरेव नास्ति। तत्र सत्यनारायणशास्त्रिणाम् अनुग्रहः तस्य निरवग्रहः आसीत् अहं जानामि। वैयक्तिकविषये अपि तैः बहु साहाय्यं कृतं तस्य विषये। अनन्तरं सः न्यायशास्त्रपठनार्थं तिरुपति आगतवान्। आगमनकाले भवन्तः आश्चर्यम् अनुभवेयुः सः माध्वः कन्नडं जानाति तत्र आन्ध्रदेशे आसीत् तेलुगु सम्यक् जानाति तमिळ् भाषायां पत्रं लिखितवान् मम कृते तमिळ् लिखितुं जानाति सः पत्रं लिखितवान् अहम् आगत्य पठितुम् इच्छामि इति। एवम् आसीत् तत्र अस्माकं गृहे एकः आसीत् अस्माकं गृहे सामान्यतः बहवः आगत्य पठितवन्तः सः एक एव मम पुत्रैः साकं तत्र अत्यन्तं परिचयवान् आसीत् गृहे अन्यतमः आसीत् बहु तत्र वक्तुं शक्यते गतः तत्र तु इदानीं चिन्तनं क्रियते इति बहु कष्टं भवति। अस्तु सर्वेषां कृते धन्यवादः। आचार्यः पूज्यानां चरणेषु मयापि वाक्पुष्पाञ्जलिः दातव्या इति कृत्वा भवताम् अनुमतिः अपेक्षते। अवश्यं कुर्वन्तु अवश्यं कुर्वन्तु। आदिशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। परमपूज्यः कुलपतयः एवञ्च उपस्थिताः विद्वांसः विद्यानुरागिनश्च भवतः सर्वान् प्रणिपत्य येषां स्मृतौ यं वाक्यार्थसभा आयोजिता वर्तते ते पूज्याः वेङ्कटरमणमहोदयाः तैः साकं मम परिचयः अहमदनगरपरीक्षायाम् एवञ्च हैदराबादसभायां जातः। अत्यन्तम् उत्कृष्टाः विद्वांसः पूज्याः इति अस्माभिः तेषां विद्यावंशपरम्परां दृष्ट्वा अवगन्तुं शक्यते। अतः अद्य पूज्यानां प्रातस्मरणीयानां रमणमहोदयानां चरणारविन्दयोः वाक्पुष्पाञ्जलिः समर्पयितव्या इति कृत्वा ईषत् कालः यद्यपि नास्ति तथापि ईषत् किञ्चित् निवेदयामि। तत्र अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रे
प्रत्यय पर्युदासः साक्षात् भगवता पाणिनिना कृतः वर्तते। प्रत्ययान्त पर्युदासः न कृतः, किन्तु वृत्तौ भट्टोजि दीक्षितेन प्रत्ययान्त पर्युदासः कृतः। अतएव धातुं प्रत्ययं प्रत्ययान्तं च वर्जयित्वा अर्थवत् शब्दस्वरूपं प्रातिपदिक संज्ञकं स्यात् इति अर्थः दीक्षितैः निर्दिष्टः। तत्र प्रत्ययान्त पर्युदासे किं प्रमाणम् इत्याकांक्षायां मनोर्मायां मूलग्रन्थे यदि प्रत्ययान्तो न पर्युदस्येत तथा सति कृत्तद्धित समासाश्च इति सूत्रे तद्धितान्तस्य संज्ञा विधानं व्यर्थं स्यात् इति दीक्षितैः उक्तम्। तस्य दीक्षित ग्रंथस्य अयम् आशयः, अर्थवत् सूत्रे यदि प्रत्ययान्त पर्युदासः न क्रियेत तथा सति उपगोः अपत्यम् इति विग्रहे उपगु नस् शब्दात् अण प्रत्यये उपगु नस् अण इत्यस्य धातु भिन्नत्वात् प्रत्यय भिन्नत्वात् अर्थवत् शब्द स्वरूपत्वाच्च पूर्व सूत्रेनैव प्राप्तायां प्रातिपदिक संज्ञायां तस्य प्रातिपदिक संज्ञा विधानार्थं कृत्तद्धित समासाश्च इति सूत्रे तद्धित ग्रहणं व्यर्थं स्यात्। अतः अदः तद्धित ग्रहणमेव अर्थवत् सूत्रे प्रत्ययान्त पर्युदासे प्रमाणं भवति इति दीक्षितानां आशयः। किन्तु अधुना वैयाकरणानां प्रत्ययान्त पर्युदासः इत्यनेन प्रत्ययान्त तदादि पर्युदासः अयम् अर्थः अपेक्षितो वर्तते, न तु केवलं प्रत्ययान्त पर्युदासः। प्रत्ययान्त पर्युदास प्रत्ययान्त तदादि पर्युदास इत्यनयोः कः भेदः इति चेत्, यदि पूर्वसूत्रे प्रत्ययान्त पर्युदासः एव क्रियते तदा उत्तरसूत्रे समासग्रहणस्य विध्यर्थत्वं भवति। यदि पूर्वसूत्रे प्रत्ययान्त तदादि पर्युदासः क्रियते तथा सति कृत्तद्धित समासाश्च इति सूत्रे समासग्रहणस्य नियमार्थत्वं भवति इति भेदः वर्तते। तर्हि प्रत्ययान्त तदादि पर्युदास प्रत्ययान्त तदादि पर्युदासः इत्यनेन इत्यत्र प्रमाणं दीक्षितैः निरूपणीयं, किन्तु तत्तु तद्धित ग्रहणस्य न संभवति। यतोहि प्रत्ययान्त तदादि पर्युदासं विहाय केवलं लाघवात् प्रत्ययान्त पर्युदास एव क्रियते तदापि तद्धित ग्रहणस्य सार्थक्यं भवति। अतः प्रत्ययान्त तदादि पर्युदासे किं प्रमाणम् इति आकांक्षा जायते। तत्र प्रत्ययान्त तदादि पर्युदासः अयमर्थः कथं लभ्यते इति चेत् उच्यते, अप्रत्ययघटकप्रत्ययपदस्य आवृत्या प्रत्ययपदस्य प्रत्ययमात्रवृत्तिविषयताप्रयोजकत्वात् प्रत्ययमात्रवृत्तिविषयताप्रयोजकपदघटिते शास्त्रे तदादिः इत्यंशः उपतिष्ठते इत्यर्थिकया प्रत्ययग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इत्यनया परिभाषया तदाद्यंशस्य उपस्थितत्वात् तदादिविशेष्यकतदन्तविधौ येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधौ प्रत्ययान्त तदादि अयमर्थः लभ्यते। पश्चात् भेदार्थकस्य नयः सम्बन्धे सति प्रत्ययान्त तदादि भिन्नः अयमर्थः लभ्यते। नूनमेव प्रत्ययान्त पर्युदास इत्यस्य वैयाकरणैः प्रत्ययान्त तदादि पर्युदासः अयमर्थः स्वीकर्तव्यः, अन्यथा कृत्तद्धित समासाश्च इति सूत्रे कृत्तद्धित समासाश्च इति सूत्रे समासग्रहणस्य भगवता भाष्यकृता यत् नियमार्थत्वं प्रतिपादितं तन्न सङ्गच्छेत। कथं
राजन नस पुरुषु अयम समुदायः प्रत्ययान्तः प्रत्ययान्तः इत्युक्ते प्रत्ययनिष्ठ चर्मावयवता निरूपकः अयम समुदायः तर्हि प्रत्ययान्त परिउदासः क्रियते चेत् राजन नस पुरुषु अयम समुदायः प्रत्ययान्त एव प्रत्ययान्त भिन्नो नास्ति इति कृत्वा समासस्य पूर्वसूत्रेण अप्राप्तायां प्रातिपदिकसंज्ञायां तस्य प्रातिपदिकसंज्ञा विधानार्थं समासग्रहणस्य विध्यर्थत्वं स्यात् यदि प्रत्ययान्त तदादि परियुदासः क्रियते चेत् राजनस् पुरुषु अयं प्रत्ययान्त तदाद्योः समुदायः न प्रत्ययान्त तदादिः प्रत्ययान्त तदादि इत्युक्ते यस्मात् प्रत्ययः उत्पन्नः तस्य प्रत्ययस्य प्रकृतिः आद्यावयवः एवञ्च प्रत्ययः अन्तावयवः यस्य समुदायस्य स एव समुदायः प्रत्ययान्त तदादिसमुदायः परिष्काररीत्या यदि उच्यते चेत् प्रत्ययविशिष्टत्वं प्रत्ययान्त तदादित्वं वैशिष्ट्यञ्च स्वघटितत्व स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रय घटितत्व स्वेतरा घटितत्व स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रय घटक वर्णेतरा घटितत्व एतत् संबंध चतुष्टयेन आचार्य तस्य सर्वेषां संबंधानां दलकृत्यं वर्तते अनन्तरं पश्यामः इदानीं समयः अयं समुदायः प्रत्ययान्त तदादि न भवति प्रत्ययान्त तदादि भिन्नः इति कृत्वा पूर्वसूत्रेण अस्य प्रातिपदिकसंज्ञा प्राप्ता तस्यैव नियमार्थम् अतः प्रत्ययान्त तदादि अयं भिन्नः अयमर्थः वैयाकरणैः अङ्गीकर्तव्यः चरणयोः स्वकीयां प्रणमाञ्जलिं विनिवेद्य सर्वान् विदुषश्च प्रणम्य अत्रैव विरमामि धन्यवादः भवन्तः आगताः अस्माकं बिल्वेश शर्ममहाभागाः आगताः तेन अस्माकं तु यतः पङ्कजव्यासमहाभागाः सन्ति अन्ये च तेषां शिष्यास्सन्ति एव भवन्तोपि आगताः इति कृत्वा अस्माकं तत्र हेमनः परमामोदः तत्र एतादृशसभाः वर्धन्तां तत्र इदानीं धन्यवादार्पणं वेङ्कटनाथवर्यः तत्र आवश्यकता का अस्ति अस्तु करोतु करोतु तत्र तत्र औपचारिकं धन्यवादार्पणं करोतु समीचीनम् अद्यतनकार्यक्रमः न्यायवैशेषिकविभागेन प्रोफेसर् बिवि वेङ्कटरमण महोदयानां स्मृतिवाक्यार्थसभा इति समायोजिता तत्र प्रप्रथमम् अहं मदीयं कार्तज्ञं विनिवेदयामि मुख्यातिथिरूपेण अद्य ये समागताः प्राचार्याः जयतीर्थविद्यापीठस्य डाक्टर् सत्यध्यानाचार्यपट्टीवर्याः तेभ्यः विश्वविद्यालयपक्षतः न्यायविशेषविभागपक्षतश्च धन्यवादाः समर्प्यन्ते एवं कार्यक्रमस्य अस्य अध्यक्षपादाः सन्ति गुरवः नागास्त्र नदीष्णाः आचार्यः कायी देवनाथन्वर्याः तेभ्यः अपि न्यायविशेषविभागपक्षतः विश्वविद्यालयपक्षतश्च धन्यवादकुसुमाञ्जलिं समर्पयामि एवं अत्र ये उपस्थिताः सन्ति कुलसचिवाः प्रोफेसर् वि गिरीशचन्द्रवर्याः तेभ्यः अपि विश्वविद्यालयपक्षतः एवं विभागपक्षतश्च धन्यवादाः समर्प्यन्ते अन्ये ये प्रधानभूताः अद्यतनकार्यक्रमस्य अर्थात् ये स्वीयवाक्यार्थम् उपस्थापितवन्तः वेङ्कटरमणमहोदयानां शिष्याः डाक्टर् पङ्कजकुमारव्यासवर्याः एवं डाक्टर् एन् वैति सुब्रह्मण्यन् वर्याः एवं विद्वान् कृष्ण के एस् वर्याः एवं विद्वान् रामकृष्णभट्टवर्याः सर्वेभ्यः अपि न्यायवैशेषविभागपक्षतः एवं विश्वविद्यालयपक्षतश्च धन्यवादाः समर्प्यन्ते एवम् आचार्याणाम् उपरि कियती श्रद्धा वर्तते इति ज्ञातुं शक्यते येन च
इदानीम् अद्य समागता सन्ति बिल्वेश्वर्याः एवं गणेश्वरनाथ्झावर्याः अपि तेभ्यः अपि धन्यवादाः समर्प्यन्ते। एवं कार्यक्रमस्य अस्य मूलस्तम्भभूताः सन्ति अस्माकं विभागाध्यक्षाः डाक्टर् भास्करभट्टजोशीवर्याः, येषां प्रेरणया इयम् अयं कार्यक्रमः समायोजितः, तेभ्यः अपि धन्यवादाः समर्प्यन्ते। एवम् अस्माकं वेदान्तविभागस्य कर्णाटकसंस्कृतविश्वविद्यालयस्थ वेदान्तविभाग अध्यक्षाः आचार्याः पाण्डुरङ्गीवर्याः, एवं डीन् महाभागाः शिवानीवर्याः, अन्ये च ये अत्र समवेताः सन्ति तेभ्यः सर्वेभ्यः अपि विश्वविद्यालयपक्षतः एवं न्यायविशेषविभागपक्षतश्च धन्यवादाः समर्प्यन्ते। कार्यक्रमस्य अस्य संयोजकाः सन्ति वेदेश नागसंपिकेवर्याः एवं वीवीएसआर लक्ष्मीमहाभागाः, ताभ्यः अपि धन्यवादाः समर्प्यन्ते इत्युक्त्वा विरमामि। शान्ति मन्त्रपरस्परं कार्यक्रमस्य अस्य समापनं भवतु इति आचार्याणां सविधे सम्प्राप्ते आचार्याः कुलपतिवर्याः। आम् शान्तिमन्त्रेण समाप्य आचार्याः सन्ति एवम् आचार्याणाम् अनुमतिं स्वीकृत्य ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःख भाग् भवेत्। ॐ शान्ति शान्ति शान्ति। सर्वेभ्यः धन्यवादाः, पुनर्मिलामः, नमस्कारः।